आत्मनस्तु कामाय इत्यस्य जीवात्मपरत्वेऽपि आत्मावारे द्रष्टव्यः इति तु परमात्मविषयमेव इति ग्रन्थः। आत्मशब्दस्य प्रथमप्रतिपन्नार्थः जीवात्मा इति, तस्य परित्यागः न कर्तव्यः। अतः आत्मनस्तु कामाय इत्यत्र जीवात्मा वक्तव्यः, आत्मावारे द्रष्टव्यः इत्यत्रापि जीवात्मा वक्तव्यः इति कश्चित् पृच्छति चेत् आत्मनस्तु कामाय इत्यत्र जीवात्मा अर्थः भवति चेदपि आत्मावारे द्रष्टव्य इत्यत्र जीवात्मा नार्थः। कथम् इति चेत् अन्वयः उच्यते। नवारे पत्युः कामाय पतिप्रियो भवति इत्यत्र पत्युः कामाय इष्टसम्पत्तये पतिः प्रियो भवति इत्यत्र तत्परवशेन इति योजनीयम्। प्रतिसम्बन्धी यः पदार्थः वर्तते सः तदधीनः, अस्वतन्त्रः, ग्राह्यः। पत्युः इष्टसम्पत्तये पत्युः इष्टपूर्त्यर्थं पत्युः शेषित्वसम्पादनार्थं तत्परवशेन प्रतिसम्बन्धिना पतिः प्रियः न भवति। पत्युः इष्टसम्पत्त्यर्थं पतिपरवशस्य पतिः प्रियः न भवति। पत्युः इष्टसम्पत्त्यर्थं तत्परवशनिरूपितप्रियत्वं तस्य कुतः न भवति इति चेत् तत्र श्रुतप्रकाशिकायाम् अवतरणे उक्तमस्ति, न हि तत्तत्परतन्त्रः भोक्ता भुङ्क्ते, अपि तु स्वातन्त्र्येण तत्स्वीकारपरित्यागक्षमः इति। परतन्त्रः भोक्ता न भुङ्क्ते। पतिनिरूपित प्रतिसम्बन्धित्व आश्रयः यदि परतन्त्रः भवति तदानीं न भोक्ता भवति। तत्स्वीकार परित्यागक्षमत्वं यदि स्वातन्त्र्येण तस्य भवति तदानीमेव तस्य भोक्तृत्वं भवति। लोके तथैव दृश्यते। लोके तथैव दृश्यते। यद् वस्तु स्वकीयं भवति यथेष्टविनियोगार्हं भवति तद्वस्तु सः भुङ्क्ते। यद्वस्तु निरूपितं स्वातन्त्र्यम् अस्य नास्ति तदानीं सः न भुङ्क्ते। न हि सेवकः स्वामिनः वस्तु भुङ्क्ते। सेवकः स्वामिनः पदार्थं प्रति भोक्ता न भवति। कुतः? स्वामिनिरूपितपारतन्त्र्यमस्य अस्ति, स्वामिपदार्थनिरूपितपारतन्त्र्यमपि अस्य अस्ति। अतः स्वामिपदार्थम् अयं न भुङ्क्ते। तदेव नवारे पत्युः कामाय पतिप्रियो भवति इत्यस्य अर्थः। आत्मनस्तु कामाय पतिप्रियो भवति इत्यस्य कोऽर्थः इति चेत् आत्मनः इष्टसम्पत्तये स्वतन्त्रेण स्वप्रियत्वेन पतिः उपादेयः भवति। अयम् आशयः पत्युः इष्टसम्पत्तये तत्परवशेन पतिः प्रियः न भवति, परन्तु पतिः प्रियः भवति कदा? प्रतिसम्बन्धी यदि स्वतन्त्रः भवति। प्रतिसम्बन्धी यदि स्वतन्त्रः भवति। प्रतिसम्बन्धी यदि स्वतन्त्रः भवति
तदानीं तावत् स्वप्रियत्वेन उपादीयन्ते। प्रतिसम्बन्धी स्वतन्त्रः कदा भवति? आत्मा भवति चेत्। प्रतिसम्बन्धी आत्मा यः भवति तस्य इष्टसम्पत्तये, तस्य शेषित्वार्थं, तस्य भोक्तृत्वार्थं, तस्य स्वतन्त्रत्वात् पतिः प्रियः भवति। पतिः प्रियः भवति। अयम् आशयः कं प्रति पतिः प्रियः भवति इति चेत् जायादिकं प्रत्येव पतिः प्रियः भवति। जायादिनिरूपितप्रियत्वं पत्युः कदा भवति इति चेत् जायायाः स्वातन्त्र्यमिति न भवति, तदानीं न भवति। परन्तु आत्मनः स्वातन्त्र्यम् अस्ति इति कृत्वा आत्मनः इष्टसम्पत्तये स्वतन्त्रेण आत्मना स्वप्रियत्वेन नाम आत्मनिरूपितप्रियत्वेन पतिः उपादीयते। तत्र आत्मशब्देन जायायाः आत्मा ग्राह्यः। एवञ्च किम् आयातं? स्वातन्त्र्यमेव नियामकम् इति। स्वातन्त्र्यमेव नियामकम्। एवञ्च किम् आगतमिति चेत् स्वातन्त्र्यं तावत् जीवात्मस्वरूपे प्रकृष्ट आनन्दस्वरूपे निष्कृष्टे जीवात्मनि वर्तते इति कृत्वा तस्यैव ध्येयत्वं भवतु इति शङ्कायां तत्र उच्यते आत्मा वा रे द्रष्टव्यः इति। निष्कृष्टः आत्मा स्वतन्त्रः भवति। तदिष्टसम्पत्तये स्वप्रियत्वेन पतिः उपादेयः भवति इति यदुच्यते तर्हि निरवधिकस्वातन्त्र्यं तदपेक्षया परमात्मना भवति इति कृत्वा स एव किल ध्यातव्यः भवति इति अर्थः। अयम् आशयः येन स्वातन्त्र्येण स्वात्मदर्शने प्रवर्तते, स्वशब्देन प्रतिसम्बन्धी स्वीक्रियते। स्वात्मदर्शने नाम प्रतिसम्बन्ध्यात्मदर्शने प्रवर्तते, तेनैव स्वातन्त्र्येण अनवधिकातिशय आनन्दरूप परब्रह्म प्राप्तो प्रवर्तते। तस्यैव स्वाभाविक निरतिशय आनन्दयोगात्। तत्र आनन्दयोगादिति किमर्थम् उच्यते? स्वातन्त्र्यकिल नियामकम् इत्युच्यते, आनन्दयोगः इति किमर्थम् उच्यते चेत् आनन्दस्वरूपत्वमेव तद् नियामकं वर्तते। प्रकृष्ट आनन्दस्यैव प्रेक्षितव्यतारूप अर्थौचित्य अतिशयात् आत्मशब्दार्थवैरूप्यं षोडव्यम्। प्रकृष्ट आनन्दः एव प्रेक्षितव्यतारूप अर्थे औचित्यातिशयः वर्तते। प्रेक्षितव्यता प्राप्तुम् इष्टं प्रेक्षितम्, प्राप्तुम् येष्टव्यं प्रेक्षितव्यम्। प्रेक्षितव्यतारूप अर्थ औचित्यं, प्रेक्षितव्यतारूपः यः अर्थः तत्र औचित्यं वर्तते। औचित्यं प्रेक्षितव्यत्वम् आनन्दे भवति। आनन्दं किल जनाः प्राप्तुमिच्छन्ति। यदि प्रकृष्टानन्दः लभ्यते तत्र प्रेक्षितव्यता भवति। यदि निरवधिक अतिशय आनन्दो लभ्यते तत्र प्रेक्षितव्यता अतिशयः वर्तते। एवञ्च
आत्मशब्दवैरूप्यं यद्यपि वर्तते, प्रथमात्मशब्दः जीवात्मपरः, द्वितीयात्मशब्दः परमात्मपरः इति वैरूप्यं यद्यपि वर्तते, तथापि इदं वैरूप्यं सोढव्यम्। यथा वा सन्धे सृष्टिराहरी इत्यत्र स हि कर्ता इत्यत्र तच्छब्देन जीवात्मा नोच्यते। यद्यपि तत्र पूर्वं जीवात्मा प्रकृतः, तथापि अर्थौचित्यं परमात्मने वर्तते। तादृश विचित्रार्थसर्गकरत्वं जीवस्य न सम्भवति इति कृत्वा परमात्मने एव तस्य सम्भवः। तद्वत् अत्रापि पूर्वम् आत्मशब्दस्य जीवात्मपरत्वेपि अत्र परमात्मपरत्वं स्वीकर्तव्यम् इति। एवञ्च स्वप्रियत्वेन उपादीयन्ते इत्यत्र स्वशब्देन आत्मा स्वीकर्तव्यः, प्रतिसम्बन्ध्यात्मा स्वीकर्तव्यः। ज्ञायते वा? मुण्डकोपनिषदि तपसा चीयते ब्रह्म इत्यत्र ब्रह्मशब्दः परमात्मपरः। तस्मादेतद् ब्रह्म नामरूपम् अन्नं च जायते, तत्रैव ब्रह्मशब्दः प्रकृतिपरः। तस्मात् एव आत्मनः निरुपाधिक निर्दोष निरवधिक प्रियः परमात्मा स एव हि द्रष्टव्यः, न दुःखमिश्र अल्प सुख दुःखोदर्काः परायत्त तत्तत् स्वभावाः विषयाः इति। इदं तावत् जीवात्मनः निराकरणे युक्तितया उक्तम्। दुःखमिश्र अल्प सुख दुःखोदर्काः, दुःखमिश्रत्वविशिष्ट अल्पसुखम्। इदं सुखं दुःखमिश्रम्। दुःखोदर्कम्, दुःखोदर्कः नाम उदर्कशब्दः भाविनी अर्थे। इदानीं मया वेदान्ताध्ययनं क्रियते। कुतः क्रियते? इदं सुखोदर्कम् इति प्रयोगक्रिये सुखाय भवति इत्यर्थे सुखोदर्कम् इति प्रयुज्यते। परायत्त तत्तत् स्वभावाः पतिपुत्र पतिजाया पुत्र वित्तालयः इति। अस्तु, इदं तु सम्यक् आगतं किल? अस्मिन्स्तु प्रकरणे जीवात्मवादिशब्देनापि परमात्मन एव अभिजानात् आत्मनस्तु कामाय आत्मावारे द्रष्टव्य इति पूर्वोक्तप्रक्रियया उभयत्र आत्मशब्दौ एकविषयौ। अत्र वदति अस्मिन् प्रकरणे जीवात्मवादिशब्देनापि परमात्मनः एव अभिधानात् इति। तत्र एतावत्पर्यन्तं जीवात्मपरत्वेपि अनुपत्तिर्नास्ति इत्युक्तम्। इदानीं तावत् जीवात्मवादिशब्देनापि परमात्मैव अस्मिन् शब्दे अस्मिन् प्रकरणे उच्यते इति कृत्वा आत्मनस्तु कामाय इत्यत्र परमात्मा एव वक्तव्यः इति निगमितं वर्तते। मध्ये आगतं तद् मतान्तरेणापि जीवशब्देन परमात्माभिधान उपादानायाः तत्र प्रतिज्ञासिद्धेः लिङ्गम् आश्वरथ्यः। तत्र आश्वरथ्यादीनां मतमत्र उपपद्यते। मतान्तरेणापि जीवशब्देन परमात्मा वक्तुं शक्यते। कथम्? एकविज्ञानेन सर्वविज्ञानप्रतिज्ञासिद्धेः इदं लिङ्गम्, प्रतिज्ञासिद्धेः इदं लिङ्गम्। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञायाः सिद्धिः अपेक्षिता। तत्र किं लिङ्गम्? जीवात्मवाचिशब्दैः परमात्मनः अभिधानम्। जीवात्मवाचिशब्दैः परमात्मनः अभिधानम् एकविज्ञानेन सर्वविज्ञानप्रतिज्ञासिद्धेः लिङ्गम्। जीवात्मवाचिशब्दैः परमात्मनः अभिधानेन किं ज्ञायते? एकविज्ञानेन सर्वविज्ञानप्रतिज्ञानं लभ्यते। सर्वे शब्दाः भगवद्वाचकाः इति कदा भवति? अन्तर्यामित्वे भवति। अनेन एकविज्ञान सर्वविज्ञानप्रतिज्ञा सिद्ध्यति किल? एकविज्ञानेन प्रतिज्ञा भविष्यति इति प्रतिज्ञा तु उपपन्ना
उपपन्ना इति कथं ज्ञातुं शक्यते? सर्वे शब्दाः इति भगवद्वाचकाः। यद्यं जीवः परमात्मकार्यतया परमात्मैव न भवेत्, परमात्मकार्यतया परमात्मा अभिन्नः जीवः इति न भवेत्, तद्व्यतिरिक्तता भवेत्। अतः एकविज्ञान सर्वविज्ञान प्रतिज्ञानं न भविष्यति। आत्मा वा इदमेकैव अग्रासीत् इति प्राक्सृष्टे एकत्वावधारणात्, प्राक्सृष्टेः सृष्टेः प्राक् एकत्वावधारणं वर्तते। यथा सुदीप्तात् पावकात् विस्फुलिङ्गाः सहस्रशः प्रभवन्ते स्वरूपा, तथा अक्षरात् अक्षरशब्दवाच्यात् परमात्मनः विविधाः सौम्यभावाः प्रजायन्ते तत्र चैवापि इत्यादिभिः ब्रह्मणः जीवानाम् उत्पत्तिश्रवणात् तस्मिन्नेव लयश्रवणाच्च जीवानाम् ब्रह्मकार्यत्वेन ब्रह्मणा ऐक्यम् अवगम्यते। अतः जीवशब्देन परमात्मा अभिधानम् इति। तत्र प्रतिज्ञासिद्धेः लिङ्गम् आश्वरथ्यः इति। अत्र भाष्यार्थस्तु स्पष्टः। तस्मादेव उत्पत्तिः श्रूयते, तस्मिन्नेव लयः श्रूयते, तेन ब्रह्मकार्यत्वम् अवगम्यते। ब्रह्मकार्यत्वेन किं लभ्यते? ब्रह्मणा ऐक्यं ज्ञायते इति। अत्र एवमर्थः, एकविज्ञानेन सर्वविज्ञानप्रतिज्ञासिद्धेः जीवात्मवाच्यशब्दैः परमात्माभिधानं लिङ्गम्। प्रतिज्ञासिद्धे लिङ्गम् इत्यस्य किं व्याख्यानम् चेत्, एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा वर्तते। प्रतिज्ञायाः उपपादकं किम्? कार्यकारणभावकृत ऐक्यम्। कार्यकारणभावकृतम् ऐक्यम् यदि न भवति, प्रतिज्ञायाः उपपत्तिर्भवति वा? प्रतिज्ञायाः उपपत्तिर्न भवति। एवञ्च कार्यकारणभावकृत ऐक्यम् अत्र प्रतिज्ञासिद्धिशब्देन उच्यते। ऐक्यस्य लिङ्गम् जीववाच्यशब्देन परमात्माभिधानम्। परमात्मा जीवाभिन्नः जीवात्मवाचकशब्देन अभिधीयमानत्वात्। परमात्मा जीवाभिन्नः जीवात्मवाचकशब्देन अभिधीयमानत्वात्। घटः कलशाभिन्नः कलशशब्देन अभिधीयमानत्वात्। इदमनुमानम् अत्र विवक्षितम्। अत्र अभिधीयमानत्वेन साध्यं किल? मतान्तरेणापि जीवशब्देन परमात्माभिधान उपादानम् आहयते। प्रतिज्ञासिद्धेः लिङ्गम् जीवशब्देन परमात्माभिधानम् किमर्थं कृतम्? ऐक्यस्य उपादानार्थम्। इदञ्च ऐक्यं कार्यकारणभावकृतम्। कार्यकारणभावस्तु प्रतिज्ञासिद्ध्यर्थः। प्रतिज्ञासिद्धेः इत्यस्य प्रतिज्ञा उपादक कार्यकारणभावकृत ऐक्यम् इति पर्यन्तम् अर्थः। ऐक्यस्य इदं लिङ्गम्। उत्क्रमिष्यतः एवं भावादिति औडुलोमिः इति। अयं पक्षः प्रतिज्ञासिद्धेः इति पक्षः यादवप्रकाशपक्षः इति टीकायां लिखितं वर्तते। उत्क्रमिष्यतः एवं भावादिति औडुलोमिः। औडुलोमिः आचार्यः वदति, अत्र आश्वरथस्य मतं नयुक्तम्। ब्रह्मकार्यतया ब्रह्मणा ऐक्येन एकविज्ञानेन सर्वविज्ञानप्रतिज्ञान उपादनार्थम् ब्रह्मणा जीवशब्देन प्रतिपादनम् इति। ब्रह्मणा जीवशब्देन प्रतिपादनेन ऐक्यम् प्रतिज्ञोपपादक कार्यकारणभावकृतम् ऐक्यम् लब्धम् ज्ञापितम् इत्युक्तम्। तदयुक्तम्। कुतः? न जायते म्रियते वा विपश्यति इत्यादिना अजत्वं जीवानां श्रुतम्।
अजत्वश्रुतेः जीवात्मनां प्राचीन कर्मफलभोगाय जगत्सृष्टि अभ्युपगमाच्च न जायते म्रियते वा विपश्चिति इति जीवात्मनः उत्पत्त्यभावः उक्तः। जीवात्मनां प्राचीन कर्मफलभोगाय जगत्सृष्टिः अपेक्षिता। जगत्सृष्टिर्नाम अचेतन संसर्गः अपेक्षितः, अन्यथा विषमसृष्टिः वक्तुं न शक्यते। प्राचीनकर्मफलभोगार्थमेव जगत्सृष्टिः अपेक्षिता। प्राचीनकर्मफलभोगार्थमिति न उच्यते चेत् विषमसृष्टिः कथं वक्तुं शक्यते? ज्ञायते वा? अपि च जीवस्य ब्रह्मकार्यत्वम् इति उच्यते। तर्हि जीवस्य ब्रह्मतापत्तिरूपः मोक्षः आकाशादिवत् अवर्जनीयः। जीवः यदि ब्रह्मकार्यम् आकाशादिवत्, तर्हि आकाशादेव जीवस्यापि लयः भविष्यति। तर्हि मोक्षोपायस्य च विधायिन्यः श्रुतयः व्यर्था भवेयुः किल? आकाशस्य मोक्षोपायः उच्यते वा? ज्ञायते वा? जीवस्य मोक्षः उक्तः, जीवस्य मोक्षोपायः उक्तः। कदा तत् सङ्गच्छते? जीवस्य अजत्वे एव, जीवस्य नित्यत्वे एव। जीवः यदि घटपटादिवत् भवति तर्हि तत्र मोक्षोपाय विधानम् अनावश्यकम् इति चेत् तदेव वदति। घटादिवत् कारणप्राप्तेः विनाशरूपत्वेन मोक्षस्य अपरुषार्थता च। किञ्च मोक्षः यदि लयरूपः तर्हि अपरुषार्थस्य घटः कपालताम् आपद्यते, अन्ततो गत्वा मृत्युम् आपद्यते, तर्हि अपरुषार्थः। तद्वत् जीवस्य ब्रह्मतापत्तिः यदि उच्यते तर्हि अपरुषार्थः स्यात्। एवञ्च जीवात्मनः उत्पत्तिप्रलयश्च नास्ति। तर्हि उत्पत्तिप्रलयवादिन्यः श्रुतयः सन्ति किल चेत् उत्तरत्र तद्विषये अस्माभिः उपवादनं क्रियते। वैषम्यनैर्भिण्ये न सापेक्षत्वात् उपपद्यते चापि उपलभ्यते चेत्। वैषम्यनैर्भिण्ये न सापेक्षत्वात् उत्पत्तिप्रलयप्रवाद एवं जीव तन्नास्ति, मया अन्यथा उक्तम्। उत्पत्तिप्रलयप्रवादः तत्र नात्माश्रुतेः नित्यत्वाच्च ताभ्यः इति नित्यत्वकथनावसरे उत्पत्तिप्रलयो कथं सङ्गच्छेते इति भगवता बादरायणेन प्रपञ्चयिष्यते। अतः एष सम्प्रसादः अस्मात् शरीरात् समुत्थाय परञ्ज्योतिरुपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते। यथा नद्यस्न्दवानाः समुद्रे अस्तं गच्छन्ति नामरूपे विहाय, तथा विद्वान् नामरूपात् विमुक्तः परात्परं पुरुषमपि दिव्यम् इति उत्क्रमिष्यतः परमात्मभावात् जीवशब्देन परमात्मनः विधानम् इति। जीवात्मनः अजत्वम् उच्यते, परन्तु स उत्क्रमिष्यतः उत्क्रान्तिं प्राप्स्यति किल। उत्क्रान्तिकाले परमात्मभावः तस्य वर्तते, ऐक्यं भविष्यति। जीवस्य लयः नास्ति इत्युक्तम्, परन्तु तेषां पक्षे जीवस्य परमात्मनः च उत्क्रान्ति अनन्तरम् एकत्वं भवति इति। उत्क्रमिष्यतः जीवस्य उत्क्रान्तिकाले उत्क्रान्त्यनन्तरं परमात्मभावात् जीवशब्देन परमात्मना विधानम् इति ऐक्यं किल तयोः। ऐक्यम् इति कृत्वा भाविनीं व्युत्पत्तिम् आश्रित्य परमात्मा जीववाचिशब्देन परमात्मा उक्तः। जीवः अनन्तरं परमात्मा भविष्यति। तत्र ग्रन्थारम्भे लिखन्ति भगवान् भाष्यकारः इति। भाष्यमितः परं करिष्यते। शुकप्रकाशिकाचार्यः लिखति भाष्यात् पूर्वं भगवान् भाष्यकारः इति। तद् इतः परं किल भाष्यकारः स्यात्।
चेत् भावीं संज्ञाम् आश्रित्य इति लिखन्ति वैयाकरणाः। अवस्थितेरिति काशकृत्स्नः यदुक्तम् उत्क्रमिष्यतः जीवस्य ब्रह्मभावात् ब्रह्मणः तच्छब्देन अभिधानम् इति। तत्र औडुलोमिमतं खण्ड्यते। जीवः ब्रह्मभावम् आपन्नः इति अयुक्तम्। कथम्? अयं जीवात्मा उत्क्रान्तेः पूर्वं ब्रह्म भिन्नः आसीत् किल? तच्च ब्रह्म भिन्नत्वं स्वाभाविकम् उत औपाधिकम्? स्वाभाविकम् उत औपाधिकम्? तत्रापि स्वाभाविकम् इति पक्षे पारमार्थिकम् उत अपारमार्थिकम्? इदञ्च ब्रह्म भिन्नत्वम् अथवा जीवभावः स्वाभाविकः वा औपाधिको वा? स्वाभाविकः इति पक्षे पारमार्थिको वा अपारमार्थिकः वा? स्वाभाविकः इति पक्षे ब्रह्मभावः नोपद्यते। कुतः? पूर्वे उक्तम् नैति तद्रव्यतां यतः, अन्यद्रव्यं नैति तद्रव्यतां यतः इति विष्णुपुराणे उक्तं किल? मिथ्यैतत् अन्यद्रव्यं नैति तद्रव्यतां यतः इति भेदः स्वरूपप्रयुक्तः। स्वरूपप्रयुक्तो नाम स्वरूपानुबन्धी, स्वरूपव्यापकः। स्वरूप तादात्म्यसम्बन्धेन स्वरूपं प्रति भेदः तावत् स्वरूपसम्बन्धेन व्यापकः, स्वरूपप्रयुक्तः। अतः स्वरूपे विद्यमाने भेदः कथं गच्छति? एतावत्पर्यन्तं जीवभावः आसीत्, अयं स्वाभाविकः जीवभावो नाम भेदः, अयं भेदः स्वाभाविकः इति उच्यते। कथं गतः भेदः? तत्र उच्यते भेदेन सह स्वरूपमपि अपैति इत्युच्यते चेत् तर्हि तद् विनष्टम् इति, स्वरूपं विनष्टम् इति चेत् तस्य ब्रह्मत्वं नायाति। इदमेव ब्रह्म इति कथम्? इदमेव यदि विनष्टं, भेदः विनष्टः, भेदेन सह जीवोऽपि विनष्टः इति भवति, तर्हि जीवो ब्रह्म इति पक्षः नास्ति। किञ्च जीवस्य विनाशः यदि स्वीक्रियते आत्मनाशः अपुरुषार्थः स्वीकृतः भवति। अपुरुषार्थत्वादिदोषप्रसङ्गश्च आदिशब्देन कृतहानिः अकृताभ्यागमः। जीवः यदि नश्यति कृतहानिः अकृताभ्यागमः भवति। तत्र भवता वक्तुं शक्यते जीवः मोक्षपर्यन्तं तिष्ठति, अतः कृतहानिः अकृताभ्यागमः न भवति इति चेत् तर्हि अन्यः दोषः वक्तव्यः आदिशब्देन। मोक्षाधिकारिदोषः तत्र मोक्ष अधिकारिदोषः तत्र स्वनाशेन कोऽपि प्रवर्तते। एवं स्वनाशे कोऽपि न प्रवर्तते। अधिकारिदौर्लभ्यम् अनन्तरम् उपायानुष्ठानं कोऽपि न कुर्यात् इति। अस्तु, नित्यत्वादि यदुच्यते शास्त्रेण तेषां जीवनित्यत्ववादिश्रुतिविरोधः। जीवनित्यत्वादिश्रुतिविरोधः न जायते म्रियते वा पश्यति अस्ति किल? म्रियते वा इत्यस्य अनुपत्तिः। औपाधिकः इति पक्षे पारमार्थिकत्वं स्वीक्रियते वा अपारमार्थिकत्वं स्वीक्रियते वा? मया स्वाभाविकत्वपक्षे अयं विकल्पः इति भ्रमेण उक्तम्। तत्र औपाधिकः इति पक्षे अयं पारमार्थिको वा अपारमार्थिको वा भेदः इति प्रश्नः। तर्हि पारमार्थिक औपाधिकत्वम् इति स्वीक्रियते चेत् प्रागपि ब्रह्म किल? उपाधिः परमार्थः, पारमार्थिकः उपाधिप्रयुक्तः भेदश्चेत् तर्हि प्रागपि ब्रह्मैव भवति इति कृत्वा उत्क्रमिष्यते एवं भावादिति किमर्थं वक्तव्यम्? उपाधिप्रयुक्तः भेदः इत्युक्तौ स्वाभाविकः भेदः नास्ति किल? तर्हि तु प्रागपि ब्रह्म किल? उत्क्रमिष्यतः ब्रह्मभावः इति किमर्थम् उच्यते?
ज्ञातं वा? अपि च उपाधिब्रह्मव्यतिरेकेण वस्तुन्तरं नास्ति इति कृत्वा ब्रह्म निरवयवम् अस्ति, निरवयवस्य ब्रह्मणः उपाधिना छेदनभेदनादिकं न सम्भवति इति कृत्वा उपाधिगतः एव भेदः इति वक्तव्यम्। उपाधिगतः भेदः इति उच्यते चेत् पूर्वमपि ब्रह्मैव भवति, उपाधौ भेदः वर्तते, पूर्वमपि ब्रह्मैव किल, उपाधिः पारमार्थिकः, तद्गतो भेदः, ब्रह्मणि भेदः नास्ति, एवञ्च पूर्वमपि ब्रह्मैव इति कृत्वा उत्क्रमिष्यतः एवं भावादिति कथम् अयुक्तम्? तत्र छेदनभेदनयोः भेदः समन्वयाधिकरणे उक्तः। तत्र भित्त्वा अच्छिन्नत्वेपि पाणिपादादिवत् प्रतिनियतदेशभेदेन इत्यर्थः। भित्त्वा इत्यस्य अर्थः भेदनं नाम एतैः उक्तं समीचीनं। तत्र अङ्गुल्यादेः छेदः, अङ्गुल्यादेः छेदः यथा भवति तथा छेदः छेदनशब्देन उच्यते। तत् तथा छेदः कर्तुं न शक्यते, पाणिपादादिवत् प्रतिनियतप्रदेशभेदेन व्यवस्थापनं भित्त्वा इत्यनेन उच्यते। इवर सुनद्दा सरि। इयं पंक्तिः अङ्गुल्यादेरिव छेदः न सम्भवति इति अच्छेद्यत्वं ब्रह्मणः तस्य हेतुः निरवयवत्वम्। भित्त्वा अच्छिन्नत्वेपि पाणिपादादिवत् प्रतिनियत प्रदेशभेदेन इत्यर्थः। प्रदेशभेदेन छेदनेन वा ब्रह्मणि सम्बन्धम् उपाधयः नार्हन्ति, निरवयवत्वात् अच्छेद्यत्वाच्चेत्यर्थः। तत्र एवञ्च किमागतं? छेदनं नाम पृथक्करणं, भेदनं नाम एतदवच्छिन्नप्रदेशे अस्ति अन्यत्र नास्ति इति व्यवहारः भवति। प्रतिनियतदेशतया तस्य पाणिपादादिवत् प्रतिनियतदेशतया व्यवस्थापनम्। पश्यन्तु, तत्र औपाधिकभेदः इति अपारमार्थिकः, तदानीं तत्र यदि भेदः अपारमार्थिकः तर्हि कस्य अयम् उत्क्रान्तो ब्रह्मभाव इति वक्तव्यम्। यदि भेदः अपारमार्थिकः तर्हि कस्य उत्क्रान्तिः उच्यते? भिन्नपदार्थ एव नास्ति चेत् कस्य उत्क्रान्तिः? तद् ब्रह्मण एव अविद्योपाधि तिरोहितस्वरूपस्य इति चेत् नित्यमुक्तस्वप्रकाशज्ञानस्वरूपस्य अविद्योपाधि तिरोधान असम्भवात्। नित्यमुक्तस्वप्रकाशज्ञानस्वरूपस्य अविद्योपाधि तिरोधान असम्भवात्। तत्र तिरोधानानुपत्तिः स्मर्यते। नित्यमुक्तस्वप्रकाशज्ञानस्वरूपस्य अविद्योपाधि तिरोधानं न सम्भवति। तत्र तिरोधानानुपत्तिः तत्र स्मर्यते, परन्तु एकत्रैव सूत्रे तद् उक्तमिति, एकत्रैव सूत्रार्थतया उक्तमस्ति। तत्र उत्तरत्र अंशाधिकरणे इति मन्ये, अनन्तरं वदामि। सूत्रार्थतया तिरोधानानुपत्तिः उक्ता वर्तते। तत्र अविद्योपाधि तिरोहितस्वरूपस्य ब्रह्मणः अयम् ब्रह्मणः उत्क्रान्तौ ब्रह्मभावः भवति इति चेत् तिरोधानं नाम तदेव स्मर्यते। वस्तुस्वरूपे विद्यमाने तत्प्रकाशनिवृत्तिः, प्रकाशे एव वस्तुस्वरूपमित्यङ्गीकारे तिरोधानाभावः स्वरूपनाशो वा स्यात्। तिरोधानमेव वक्तुं न शक्यते। उत्पत्ति प्रतिबन्धः इति चेत्
प्रकाश ब्रह्मणः अनुत्पाद्यत्वात् प्रकाशोत्पत्तिप्रतिबन्धः कर्तुं न शक्यते, अतः तिरोधानाभावः। प्रकाश विनाशः इति पक्षे स्वरूपनाशः एव स्वीकृतः स्यात्। अतः नित्य आविर्भूत स्वस्वरूपत्वात् तस्य उत्क्रान्तौ ब्रह्मभावे न कश्चित् विशेषः इति उत्क्रमिष्यतः इति विशेषणं व्यर्थमेव। नित्य आविर्भूत स्वस्वरूपस्य तस्य ब्रह्मणः उत्क्रान्तौ वा ब्रह्मभावे वा न कश्चित् विशेषः। उत्क्रान्तौ ब्रह्मभावे वा इत्यस्य कोऽर्थः? उत्क्रान्तिकाले वा ब्रह्मभावे वा। उत्क्रान्तौ सत्याम उत्क्रान्ते प्राक् इत्यर्थः। उत्क्रान्ते काले तदनन्तरं वा कश्चित् विशेषः नास्ति इति उत्क्रमिष्यतः इति कथनमयुक्तम्। ततः पूर्वमपि ब्रह्मभावः अस्ति इत्यर्थः। अस्मात् शरीरात् समुत्थाय इति पूर्वम् अनेवं रूपस्य न तदानीं ब्रह्मतापत्तिम् तत्र उक्तम् औडुलोमि मते अस्मात् शरीरात् समुत्थाय परञ्ज्योतिरुपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते इत्यस्ति। पूर्वम् अनेवं रूपस्य तदानीं ब्रह्मतापत्तिः उच्यते इति। तथा नास्ति। पूर्वमेव सिद्धं यत् तस्य स्वरूपं नाम स्वस्य रूपं, स्वस्य स्वभावः, स्वस्य अपघतपापत्वादिगुणाष्टकम् तत् इदानीम् आविर्भवति इत्येव अर्थः। सम्पद्य आविर्भावः स्वेन शब्दात् सम्पद्य ब्रह्मणि सम्पद्य तस्य आविर्भावः भवति, गुणाष्टकस्य आविर्भावः भवति। स्वेन शब्दात् स्वेन रूपेण अभिनिष्पद्यते इति शब्दात् इति सूत्रार्थः चतुर्थाध्याये। अतः अनेन जीवेन आत्मानुप्रविश्य यान् प्रतिष्ठन् आत्मन्तरः यमात्मा न वेद एवमेव योऽक्षरमन्तरे सञ्चरन् इति शुभाश्रुतिः अन्तःप्रविष्टशाक्ताजनानाम् इत्येतादृश्यः बह्व्यः श्रुतयः शरीरशरीरिभावम् जीवब्रह्मणोः अभिदधति। एवञ्च अवस्थितेरिति काशकृत्सः स्वशरीरभूते जीवात्मनि आत्मतया अवस्थितेः जीवशब्देन ब्रह्मप्रतिपादनम्। अवस्थितेः जीवे आत्मतया ब्रह्मणः अवस्थितेः परमात्मनः अवस्थितेः जीवशब्देन ब्रह्मप्रतिपादनम्। जीववाचिशब्दैः ब्रह्मप्रतिपादनम् इति काशकृत्सः आचार्यः मन्यते। जीवशब्दस्य जीवस्य परमात्मपर्यन्तस्य वाचकः न जीवमात्रस्य इति पूर्वमेव उक्तं नामरूपे व्याकरवाणी इत्यत्र जिज्ञासाधिकरणे। अनन्तरं च वक्ष्यते सूत्रकारेणैव स्वयमेव पूर्वमेव उक्तं तत्र परमात्मपर्यन्तस्य वाचकः कथं नामरूपे व्याकरवाणी अनेन जीवेन जीवशरीरकेण मया आत्मतया अनुप्रविश्य नामरूपे व्याकरवाणी नामरूपव्याकरणं करोमि नामरूपव्याकरणं करोमि व्याकृतः अहमेव भवामि। अहं जीवशरीरकेण मया अनुप्रविश्य स्वयमेव अहं जीवशरीरकेण मया आत्मतया अनुप्रविश्य सर्वेषु अचेतनेषु अनुप्रवेशं कृत्वा नामरूप भवामि। तर्हि तत्तच्छब्दवाच्यः तत्तद् आकारविशिष्टश्च अहमेव भवामि। एवं शरीरात्मभावेन आत्मशरीरभावेन तादात्म्योपवादने परस्य ब्रह्मणः अपगतपाप्मत्व सर्वज्ञत्वादिगोचराः। एवं शरीरात्मभावेन तादात्म्यं जीवब्रह्मणो यदि उपपद्यते तदानीं ब्रह्मणः सर्वज्ञत्व निर्दोषत्वादिगोचराः श्रुतयः सम्यक् उपपन्नाः भवन्ति। जीवस्य अविदुषः शोचतः ब्रह्मोपासनात् मोक्षवादिन्यः श्रुतयः तथैव जगत्सृष्टिप्रलय अभिधायिन्यः
जगतः ब्रह्मतादात्म्य उपदेशवादिन्यः श्रुतयः सर्वाश्च सम्यक् उपवादिताः भवन्ति इति कृत्वा काशकृत्स्नीयमेव मतं सूत्रकारः स्वीकृतवान्। तत्स्थत्वात् काशकृत्स्नः यदिह निरवहत् व्याससिद्धान्त एषः। अधिकरणसारावळि तत्स्थत्वात् काशकृत्स्नः यद् इह निरवहत् व्याससिद्धान्त एषः तदेव अत्र उच्यते। काशकृत्स्नीयमेव मतं सूत्रकारः स्वीकृतवान्। अत्र तु अन्तिमपङ्क्तिः समस्तस्य वेदान्तस्य सारतया वर्तते। शरीरात्मभावेन उपादनं कर्तव्यम्। तथा उपाद्यते चेदेव परस्य ब्रह्मणः निर्दोषत्वादिवादिन्यः श्रुतयः, जीवस्य दोषवादिन्यः श्रुतयः, जीवस्य तत्र मोक्षवादिन्यः श्रुतयः, जीवस्य अचिन्मिश्रस्य सृष्ट्यादि उपवादिन्यः श्रुतयः। एवं ब्रह्मतादात्म्योपदेशपराः श्रुतयः सर्वाः अपि श्रुतयः सम्यक् उत्पन्नाः भवन्ति सिद्धान्ते इति। इदानीम् अन्यत् अस्माभिः द्रष्टव्यम्। आत्मावारे द्रष्टव्यः इत्यत्र आत्मशब्दः परमात्मपरः, आत्मनस्तु कामः इत्यत्र आत्मशब्दः जीवपरः भवति वा न वा? जीवपरः इति सिद्धान्तः उक्तः अनन्तरं जीवात्मवादिशब्देन परमात्मन एव अभिधानात् इत्युक्तम्। इदानीम् आत्मनस्तु कामाय इत्यत्र आत्मशब्देन जीवः उच्यते वा परमात्मा उच्यते? प्रथमयोजनायां परमात्मा उच्यते, द्वितीययोजनायां जीवात्मा उच्यते, कोऽपि दोषः नास्ति। तत्र आत्मशब्दस्य परमात्मपर्यन्तत्वं वक्तव्यमिति निर्बन्धः नास्ति, द्वितीययोजनानुसारेण द्वितीययोजनायुक्तैव। परन्तु अत्र बहुत्र तत्र जीववाचिशब्दाः परमात्मपराः दृश्यन्ते। इतः परं प्रकृत्यधिकरणम्। अत्र उच्यमानः जीववाचिशब्दः कथं परमात्मा इत्यादिकं तत्र विज्ञानजन इत्यादि शब्दः। इतः परम् अयमत्र वाक्यार्थः इति वर्तते। जीववाचिशब्दः परमात्मपराः इति कुत्र उक्तम् तद् द्रष्टव्यं किल। अतः समस्तं प्रकरणं तत्र भाष्यकारः प्रतिपादयति सङ्ग्रहेण। जीववाचिशब्दाः अस्मिन् प्रकरणे परमात्मपराः इत्युक्तम्। कुत्र तथा भवति इति निरूपणार्थं तत्र प्रकरणार्थमेव सन्धिस्य प्रतिपादयति। अमृतत्वोपायः मैत्रेय्या पृष्टः, आत्मावारे द्रष्टव्यः इत्यादिना परमात्म उपासनम् अमृतत्वप्राप्ति उपायः इति आह अग्निवैक्यः। तदनन्तरम् आत्मनि खलु हरे दृष्टे श्रुते मते इति ग्रन्थेन सर्वं विदितं भवति इत्यनेन जगत्कारणमेव उपास्यम् इत्युक्तम्। आत्मनि खलु हरे दृष्टे श्रुते मते इति इदं सर्वं विदितं भवति इति कथनेन उपास्यभूतस्य परमात्मनः स्वरूपम् उक्तम्। जगत्कारणत्वेन तस्य स्वरूपम्, जगत्कारणमेव उपास्यम् इत्युक्तम्। अनन्तरं दुन्दुभ्यादिदृष्टान्तैः उपासन उपकरणभूतमनःप्रभृतिकरणनियमनं च सामान्येन उक्तं वर्तते। स यथा दुन्दुभेर्हन्यमानस्य न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय दुन्दुभेस्तु ग्रहणेन दुन्दुभ्याघातस्य वा
शब्दो गृहीतः इति तत्र वाक्यं वर्तते। स यथा शङ्खस्य आध्मायमानस्य न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय शङ्खस्य तु ग्रहणेन शङ्खध्वानस्य वा शब्दो गृहीतः स यथा वीणायै वाद्यमानायै न बाह्यान् शब्दान् शक्नुयात् इति दृष्टान्तत्रयं तत्र उक्तमस्ति। तत्र उपासन उपकरणभूत मनःप्रभृति करणानां नियमनम् उक्तं वर्तते। अस्य अर्थवर्णनम् एवम् उपनिषद्भाष्ये कृतं वर्तते। ग्रहणशब्देन निरोधः उक्तः। ग्रह उपादाने इति धातुः। ग्रहणं नाम उपादानम्, ग्रहणं नाम निरोधोऽपि। इन्द्रियनिग्रहः इत्यादौ ग्रहशब्दः निरोधपरः। गृहीतानि पुष्पाणि इत्युच्यते। गृहीतानि पुष्पाणि इत्यत्र पुष्पाणाम् उपादानम् उच्यते। गृहीताः श्रोतारः इत्यत्र श्रोतारः निरुद्धाः इत्यर्थः। सैन्येन राजा गृहीतः इत्यत्र निरुद्धः इत्यर्थः। दुन्दुभिः तत्र वाद्यविशेषः। तस्मात् शब्दः निस्सरति, तस्य निरोधं कर्तुं न शक्नोति। कथं शक्नोति इति चेत् दुन्दुभेः यदि निरोधः क्रियते, दुन्दुभ्याघातस्य निरोधः यदि क्रियते तदानीं शब्दस्य निरोधः भवति। अयमाशयः दुन्दुभेः दुन्दुभ्याघातस्य, आघातो नाम शब्दः, तयोः यदि अन्यतरस्य निरोधः भवति तदानीं शब्दनिरोधः भवति। कोऽर्थः अत्र उच्यते चेत् विषयाणाम् अपसारणं यदि भवति, यावत्पर्यन्तं विषयसम्बन्धः भवति तावत्पर्यन्तं तत्र परमात्मसाक्षात्कारः न भवति। अतः विषयाणां दूरीकरणं कर्तव्यम्। तत्र दुन्दुभ्याघातः दृष्टान्तः। दुन्दुभिदृष्टान्तः इन्द्रियस्थाने इन्द्रियाणां निरोधः कर्तव्यः अथवा विषयाणां वा अपसारणं कर्तव्यम्। उभयं न क्रियते चेत् परमात्मसाक्षात्कारः न भवति इति तदेव अत्र उच्यते। उपासन उपकरणभूत मनःप्रभृति करणनियमनम् उच्यते। करणानां नियमनं, मनःप्रभृति करणानां नियमनं दुन्दुभ्यादिदृष्टान्तैः उच्यते। करणानां नियमनं द्विधम्। विषयात् दूरे स्थानं,
अथवा इन्द्रियाणां निग्रहः उभयमपि गीतायां उक्तं किल विषया विनिवर्तन्ते निराहारस्य देहिनः तदर्थवद्यं रसोक्तस्य परं दृष्ट्वा निवर्तते इति किं भवति विषयसम्बन्धः दूरे स्थापनीयः इन्द्रियाणामपि निग्रहः कर्तव्यः विषयाणां दूरीकरणमात्रेण इन्द्रियनिग्रहः न भवति वासना तु भविष्यति विषयाः दूरे भवन्ति चेदपि तदपि अत्र उच्यते तदनन्तरं स यथा आद्रैहाग्नेः इत्यादिना स यथा सर्वासाम् अपां समुद्र एकायनम् इत्यादिना च उपास्यभूतस्य परस्य ब्रह्मण निखिलजगदेककारणत्वं सकलविषयप्रवृत्ति मूलकरणग्रामनियमनं च विस्तीर्णोपदिश्य इत्यर्थः स यथा सर्वासाम् अपां समुद्रः एकायनम् इति वर्तते तत्र आद्रैधः इति शब्दः एघशब्दः पुल्लिङ्गः अकारान्तः एधांसि इति प्रयोगः वर्तते यथैधांसि समिद्धोऽग्निः गीतायाम् एधशब्दः पुल्लिङ्गः आद्रैधाग्नेः इति आद्रैधाग्नेः इति कुतः उक्तमिति चेत् धूमं प्रति अग्निः निमित्तकारणम् जलमस्ति किल उपादानकारणम् अभिन्ननिमित्तोपादानत्व प्रतिपादनार्थम् आद्रैधः इति आर्द्रं नाम जलविशिष्टम् इति किल अर्थः धूमं प्रति अग्निः निमित्तकारणम् जलम् उपादानकारणम् परमात्मनः निखिलजगदुपादानत्वं निखिलजगत् निमित्तत्वं च उच्यते एवं वारे अस्य महतो भूतस्य निश्वसितमेतत् इति चतुर्थे पाठके प्रस्ते अत्रैव अस्ति ऋग्वेदः यजुर्वेदः सामवेदः इत्यादिकमत्र उक्तमस्ति स यथा सर्वासाम् अपां समुद्रः एकायनम् इत्युक्तम् तत्र इतः परं किमुक्तम् एकायनम् इति तत्र सर्वासां समुद्राणां सर्वासाम् अपां संग्राहकप्रदेशः कः आयनम् एकायनं नाम भूयसा संग्राहकप्रदेशः समुद्रः सर्वासाम् अपां समुद्रः एकायनं सर्वेषां स्पर्शानां संग्राहकप्रदेशः त्वक् रसानां जिह्वा संग्राहकप्रदेशः उपादाता इत्यर्थः अयनशब्दस्य एतत् सर्वम् उक्त्वा उपास्यभूतस्य परस्य ब्रह्मणः निखिलजगदेककारणत्वम् उक्तम् एतत् सर्वम् उक्त्वा सर्वासां विद्यानां हृदयम् एकायनम् इति हृदयशब्देन मनः उक्तम् एवं वाक् सर्वेषां वेदानाम् एकायनम् एतत् सर्वम् उक्त्वा स यथा सैन्धवखिल्यः इति उदके प्रास्तः इति एवं वा हरे इदं महद्भूतम् अनन्त अपारम् इति उक्तमस्ति स यथा सैन्धवघनः इत्यस्ति वा सैन्धवघनः इत्यस्ति वा सैन्धवखिल्यः इति अस्ति सैन्धवघनः इति पाठः अस्ति घनः इति सैन्धवखिल्यः इति चतुर्थे वर्तते एतत् सर्वम् अत्र भाष्ये
चतुर्थप्रपाठकम् षष्ठप्रपाठकम् च मिलित्वा लिखति। भाष्ये सैन्धवखिल्यः इति चतुर्थप्रपाठके वर्तते। उपास्य भूतस्य परस्य ब्रह्म निखिलजगते कारणत्वं सकलविषयप्रवृत्तिमूल कर्णग्रामनियमनम्। सकलविषयप्रवृत्तिमूलं किं? कर्णग्रामः। तस्य नियमनं विस्तीर्णोपदिश्य स यथा सैन्धवघनः इत्यादिना अमृतत्वोपाय प्रवृत्तिप्रोत्साहनाय स यथा सैन्धवघनः इति कुत्र अस्ति इति चेत् अत्र उपनिषद्भाष्ये मध्ये स यथा सैन्धवखिल्यः इति उक्तमस्ति। मध्ये प्रायमाशयः मध्ये उपनिषद्भाष्ये मध्ये चतुर्थप्रपाठकस्य वाक्यान्यपि आनीतानि उपमानितानि सन्ति। अत्र प्रकरणे तावत् अनन्तरं स यथा सैन्धवघनः इत्येव अस्ति। अनन्तरः अवाक्यः कृत्स्नः रसघन एव इति अस्ति। अमृतत्वोपायप्रवृत्तौ प्रोत्साहनं कर्तव्यं। तदर्थं जीवात्मस्वरूपेण अवस्थितस्य परमात्मनः अपरिच्छिन्नज्ञानैकाकारताम् उपपाद्य कृत्स्नः रसघन एव एवं वा अयमात्मा कृत्स्नः प्रज्ञानघन एव इत्यनेन तस्य अपरिच्छिन्नज्ञानैकाकारता उक्ता। अनन्तरः अबाह्यः कृत्स्नः प्रज्ञानघन एव विज्ञानघन एव इति कथनेन अस्य तु किमुक्तम्? ज्ञानैकाकारत्वम् उक्तमस्ति। एतत् सर्वम् उक्त्वा संसारदशायां भूतपरिणाम अनुवृत्तिम् विज्ञानघन एव एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इत्युक्तम्। विज्ञानघनः जीवः एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इत्यभिधाय देहोत्पत्ति विनाश अनुविधायि उत्पाद विनाशवान् भवति। अत्र विज्ञानघन एव इत्यनेन जीवात्मशरीरकः परमात्मा उक्तः। तदेव अत्र उक्तं जीवात्मस्वरूपेण अवस्थितस्य परमात्मनः अपरिच्छिन्नज्ञानैकाकारताम् उपपाद्य तस्यैव अपरिच्छिन्नज्ञानैकाकारस्य परमात्मनः संसारदशायां भूतपरिणाम अनुवृत्तिम् भूतपरिणामम् अनु वर्तते। तदेव अत्र उक्तम् विज्ञानघन एव जीवशरीरकः परमात्मा एतेभ्यः भूतेभ्यः उत्थाय तान्येव अनुविनश्यति। नाम भूतपरिणामम् अनुविनश्यति। नाम भूतपरिणामसम्बन्धः वर्तते चेत् उत्पद्यते इत्युच्यते। भूतपरिणामस्य विनाशश्चेत् अस्यापि विनाशः इति व्यवहारः। कस्य? जीवशरीरकस्य परमात्मनः। तत्र ज्ञानैकाकारत्वं नाम ज्ञानगुणकत्वं। ज्ञानैकाकारत्वं नाम कृत्स्नः अनन्तरः अबाह्यः कृत्स्नः विज्ञानघन एव इत्युक्तं खलु तदेव अत्र उच्यते। अनन्तरः स्वरूपविषयं चेत् अपरिच्छिन्न ज्ञानैकाकारत्वं परमात्मन एव न तु जीवात्मनः। परमात्मविषये एव उच्यते। तर्हि अनन्तरं तस्यैव संसारदशायाम् इत्युक्तं। तर्हि तस्यैव जीवविषये एव इदानीम् उच्यते। जीवशरीरकस्य परमात्मनः इत्युच्यते। विज्ञानघनशब्दः यद्यपि जीवपरः, जीवः एव भूतपरिणामम् अनुविनश्यति।
तथापि अत्र विज्ञानः शब्देन परमात्मा उच्यते। एवं किल स यथा सैन्धो घनः अनन्तरः अबाह्यः कृत्स्नः रसघन एव एवं वा अरे अयमात्मा अनन्तरः अबाह्यः कृत्स्नः प्रज्ञानघन एव एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति न प्रेत्य संज्ञा अस्ति इति वदति। किमर्थम् पूर्वं सर्वं परमात्मविषयकतया एव उक्तमस्ति। झटिति स यथा इत्यत्र सः इत्यनेन जीवात्मा कथं वक्तुं शक्यते? परमात्मा एव उच्यते। परन्तु परमात्मनः कथं विज्ञानघनत्वं भूतानुवृत्तित्वम् इति चेत् तदानीं जीवशरीरकत्वेन वक्तव्यम् इति अभिप्रायः। तत्र कः किल क्लेशः अस्ति? तत्र कः किल न प्रेत्य संज्ञा अस्ति इति अनन्तरम् उच्यते। तत्र प्रेत्य नाम चर्मदेहवियोगः, चर्मदेहवियोगानन्तरम् एवं प्रेते विचिकित्सा मनुष्ये इत्यत्रापि तथैव अर्थवर्णनं कृतम्। तत्र मुक्ते मोक्षे मोक्षविषयकप्रश्नोऽयम् इत्युक्तम्। अत्रापि प्रेत्य चर्मदेहवियोगं प्राप्य मोक्षदशायां स्वाभाविक अपरिच्छिन्न ज्ञान संकोचाभावेन न संज्ञास्ति। संज्ञा नाम न प्रेत्य संज्ञास्ति। मोक्षदशायां स्वाभाविक अपरिच्छिन्न ज्ञान संकोचाभावेन स्वाभाविक अपरिच्छिन्नं ज्ञानं यदस्ति तस्य संकोचाभावेन संज्ञा नास्ति। संज्ञा नाम समिति एकीकारे भूतसङ्घातेन एकीकृत्य आत्मनि ज्ञानं नास्ति। अहं देवः अहं मनुष्यः इति एकीकृत्य ज्ञानम् इदानीमस्ति किल? अहं देवदत्तः अहं यज्ञदत्तः इति ज्ञानमस्ति किल? तद् ज्ञानं तु तदानीं नास्ति। देवादिरूपज्ञानाभावम् उक्त्वा पुनरपि यत्र हि द्वैतमिव भवति, यत्र हि यस्यामवस्थायां द्वैतमिव भवति तत्र इव शब्दः स्वातन्त्र्यस्य अप्रामाणिकत्वद्योतकः। द्वैतं पृथक्त्वं, द्वैतं पृथक्त्वं, पृथक्त्वं आचार्यैः उच्यते, अस्मदाचार्यैः इवेति अलीगे। पृथक्त्वं स्वनिष्ठतया पृथक्त्वं, स्वातन्त्र्यं स्वनिष्ठतया पृथक्त्वं। स्वनिष्ठतया यत् पृथक्त्वम् इव भवति तदेव श्रुतप्रकाशिकायाम् उक्तम्। इव शब्दः स्वातन्त्र्यस्य पृथक्त्वस्य अप्रामाणिकत्वद्योतकः। तत् तथा इतरः परमात्मनः इतरं स्वनिष्ठं वस्तु इतरेण स्वनिष्ठदर्शनसाधनेन, स्वनिष्ठ नाम इतरेण परमात्मभिन्नेन परमात्मा पृथग्भूतेन पश्यति इत्युच्यते। यत्र तु यस्यां मुक्तिदशायां सर्वम् आत्मैव अभूत्, परमात्मात्मकत्वेन सर्वम् आत्मैव परमात्मात्मकत्वेन अभूत् प्रकाशते, तत् तदा कः चेतनः केन करणेन कं स्वनिष्ठमर्थं पश्येत्? अब्रह्मात्मकं स्वनिष्ठतया भासमानं वस्तु तद्दर्शनसाधनं तद्दृष्टा च मुक्तिदशायां नास्ति इत्यर्थः। स्पष्टम्। सर्वं स्वनिष्ठमिति। इतरः स्वनिष्ठः, इतरं स्वनिष्ठम्। स्वनिष्ठः स्वनिष्ठो नाम पृथग्भूतः इत्यर्थः। पृथग्भूतः पृथग्भूतेन करणेन पृथग्भूतं पश्यति। कदा? संसारित्वावस्थायाम्। तदेव अत्र उच्यते अब्रह्मात्मकत्वेन नानाभूतवस्तुदर्शनम् अज्ञानकृतम्। इदं तावत् अज्ञानकृतं कर्मकृतं। निरस्तनिखिल अज्ञानस्य ब्रह्मात्मकं कृत्स्नं जगत् अनुभवतः ब्रह्मव्यतिरिक्तवस्त्वन्तराभावेन भेददर्शनं निरस्य।
येनेदं सर्वं विजानाति भेददर्शनं निरस्य भेददर्शनं नास्ति इति केन कं पश्येदित्युक्तम्। अनन्तरं येनेदं सर्वं विजानाति तं केन विजानीयात् इति। येन परमात्मना प्रसन्नेन अनुगृहीतः, येन इदं सर्वं विजानाति, येन परमात्मना इदं सर्वं विजानाति, इदं सर्वं विजानाति, सर्वज्ञो भवति, तं केन विजानीयात्, तं परमात्मानं केन विजानीयात् इति प्रश्नः कृतः। जीवात्मा स्वात्मतया अवस्थितेन येन परमात्मना आहितज्ञानः सन्, प्रसन्नेन परमात्मना आहितज्ञानः सन् इदं सर्वं विजानाति, अयं तं परमात्मानं केन विजानीयात्, न केनापि विजानीयात्। कुतः? परमात्मा दुरवगमः इति उक्त्वा स एष नेति नेति इत्यादिना, स एष नेति नेति तत्र प्रकरणे नास्ति। अयं सर्वेश्वरः स्वेतरसमस्तचेचिद्वस्तुविलक्षणरूप एव सर्वशरीरः सर्वात्मतया अवस्थितः इति स्वशरीरभूतचेचिद्वस्तुगतैः दोषैः न संस्पृश्यते इत्यभिधाय तत्र मध्ये मध्ये चतुर्थप्रपाठक वाक्यान्यपि अत्र उपात्तानि वर्तन्ते। स एष नेति नेति इति। अयं परमात्मा स्वेतर समस्त चेचिद्वस्तु विलक्षणः न इति नेति, इति न इति न, सः एतादृशः नास्ति इति तस्य वैलक्षण्यम् उक्त्वा सः सर्वशरीरतया सर्वात्मतया अवस्थितः। तेन तस्य किं वैलक्षण्यम्? सर्वशरीरत्वेन सर्वशरीरकत्वेन सर्वात्मत्वेन अवस्थितः परमात्मा शरीरगतैः दोषैः न स्पृश्यते इति तस्य वैलक्षण्यम्। इति न इत्युक्त्वा विज्ञातारम् अरेकेन विजानीयात्, विज्ञातारम् अरेकेन विजानीयात् इति। स्वेतर समस्त चेचिद्वस्तु विलक्षण स्वरूप एव इत्यस्य श्रुतप्रकाशिका चेचिद्गत प्रकाराणां प्रमाणान्तर सिद्धत्वात् इति शब्दद्वयेन तत्प्रकारमनूद्य निषेधद्वयेन चिद्गतः अचिद्गतश्च प्रकारः विदस्यते। विहितप्रकारस्य निषेधायोगात् विहितप्रकारः निषेद्धुं न शक्यते। अतः स्वेतर समस्त चेचिद्वस्तु विलक्षण रूप एव स्वशरीरभूत चेचिद्वस्तु गतैर्दोषैः न संस्पृश्यते इत्यभिधाय चेत् प्रमाणान्तर सिद्धः चेतनाचेतनगतः दोषाः प्रमाणान्तर सिद्धाः चेतनाचेतनगताः दोषाः तत्र निरस्यन्ते। स्वस्मिन्नेव ये विशेषाः विहिताः सन्ति श्रुतौ तेषां निषेधः कर्तुं न शक्यते। नेति नेति इत्यनेन भगवत्येव पूर्वं विहिताः अपगतपापत्वादयः सत्यसङ्कल्पत्वादयः ये धर्माः तेषां निषेधः न क्रियते। चेतनाचेतनयोः ये धर्माः दोषाः प्रमाणान्तरसिद्धाः तेषां भगवति प्राप्त्यभावः उच्यते। नाम स एषः इति पदद्वयेन अनुवादो वा? स एषः इति कुत्र अस्ति? स एष नेति नेति इत्यस्ति, तत्र पदद्वयेन निषेध पदद्वयेन इति कुत्र अस्ति? इति शब्दद्वयेन तत्प्रकारम् अनुद्य एवम् इति शब्दद्वयेन इति शब्दद्वयेन इति नास्ति। स्वेतर समस्तवस्तु समस्त चेचिद्वस्तु विलक्षण स्वरूप एव इति चेचिद्गत प्रकाराणां तत्र स्वेतर समस्तवस्तु समस्त चेचिद्वस्तु विलक्षण रूप एव इति प्रतीकम्। तत्र इति नास्ति किल,
अनन्तरं तावत् सर्वशरीरः सर्वात्मतया अवस्थित इति स्वशरीरभूत चिद्वस्तुगतैर्दोषैः न संस्पृश्यते इति तत्र इति द्वयं वर्तते। श्रुतिगत इति नेति नेति इत्यत्र इति द्वयं वर्तते, तस्य विवरणं टीकायां क्रियते। तथा उक्तं वा? इति शब्दद्वयेन इत्यत्र प्रतीकमेव पातः। चिदचित्गतप्रकाराणां प्रमाणान्तरसिद्धत्वात् इति शब्दद्वयेन प्रकारमनोद्य। श्रुतप्रकाशिका पङ्क्तिं पश्यन्तु। श्वेतरसमस्तचेचिद्वस्तुविलक्षणस्वरूप एवेति चेचिद्गतप्रकाराणां प्रमाणान्तरसिद्धत्वादिति शब्दद्वयेन तत्र तु इति शब्दद्वयं श्रुत्युक्त इति शब्दद्वयं नोक्तम्। स एष नेति नेति इत्यादिना अयं सर्वेश्वरः समस्त चेचित् वस्तु विलक्षण स्वरूप एव। तत्र इति शब्दद्वयेन तत्र इति शब्दद्वयेन मूलगतमस्ति वा? अनन्तरं निषेधद्वयेन इत्यपि अस्ति, अतः इति न इत्यस्य चेचित् वस्तु चेचिद्गतप्रकाराणां प्रमाणान्तरसिद्धत्वात् इति शब्दद्वयेन तत्प्रकारमनोद्य निषेधद्वयेन चिद्गतः अचिद्गतस्य प्रकारो विदस्यते। तर्हि पङ्क्तिः कथम् अन्वेति? श्वेतरसमस्तचेचिद्वस्तुविलक्षणस्वरूप एवेति एवं सुकुर्मः। श्वेतरसमस्तचेचिद्वस्तुविलक्षणस्वरूप एवेति इति प्रतीकधारणं तज्जातं। चेचिद्गतप्रकाराणां प्रमाणान्तरसिद्धत्वात् उपमानं चेचिद्वस्तु गताः प्रकाराः प्रमाणान्तरसिद्धाः, अतः इति शब्दद्वयेन समीचीनम् इति शब्दद्वयेन तत्प्रकारमनूद्य चिद्गतप्रकारः अचिद्गतप्रकारश्च अनूद्यते। चिद्गतप्रकारः अचिद्गतप्रकारश्च अनूद्यते। अनूद्य न इति निषेधद्वयेन चिद्गतः अचिद्गतश्च प्रकारः विदस्यते। विहितप्रकारस्य निषेधायोगादितस्ति। विहितप्रकारस्य निषेधायोगादि पंक्त्या ब्रह्मणि विहितप्रकारः अत्र न निषिध्यते। चिद्गतः अचिद्गतश्च प्रकारद्वयम् इति प्रकारद्वयं वर्तते किल प्रमाणान्तरसिद्धं। तत् प्रकारद्वयम् इति शब्दद्वयेन अनूद्य नञ्द्वयेन तयोः निषेधः क्रियते। ब्रह्मणि ये धर्माः विहिताः तेषां निषेधः अत्र न क्रियते, परैः तथैव उच्यते। तदुपरि विज्ञातारम् अरे केन विजानीयात् इति इत्युक्त अनुशासना असि मैत्रेयी। ये मैत्रेयी विज्ञातारम् अरेकेन विजानीयात् इति उक्त अनुशासना असि इत्युक्त उक्तम् अनुशासनं यस्याः कृते अनुशासना अति मैत्रेयी। एतावत् अरे खलु अमृतत्वमिति समस्तवस्तु विजातीयं निरस्त निखिल दोषगन्धं निखिल जगदेक कारणभूतं सर्वस्य विज्ञातारं पुरुषोत्तमं उक्त प्रकाराद उपासनादृते केन विजानीयात् इतीदमेव अमृत उपासना अमृतत्वोपायः ब्रह्म प्राप्तिरेव च अमृतत्वम् अभिधीयते इत्युक्तवान्। विज्ञातारम् अरे केन विजानीयात् इति उक्त अनुशासना असि मैत्रेयी इत्यस्ति किल। विज्ञातारं परमात्मानं केन विजानीयात् इति प्रश्नः कृतः। तत्र समाधानं तत्रैव उक्तम्। तत्र विज्ञातृशब्दः परमात्मपरः सर्वज्ञत्वादिगुणविशिष्टः इत्यर्थः।
इति उक्त अनुशासनासी इत्यस्ति किल तस्य विवरणं क्रियते। उक्त सर्वस्य विज्ञातारं पुरुषोत्तमम् उक्त प्रकारादृते उक्त प्रकाराद उपासनादृते केन विजानीयात् इति इदमेव समाधानम्। इदमेव समाधानं विज्ञातारमनेकेन विजानीयात् इति तु प्रश्नवाक्यं भवति। इदमेव समाधानं भवति। उक्त प्रकाराद उपासनादृते केन विजानीयात् एवञ्च इत्युक्त उपासना असि एत उपासनं तावत् तावकते उक्तमेव वर्तते। ब्रह्मप्राप्तिरेव च अमृतत्वम् अभिधीयते। एतावत् अरे खलु अमृतत्वम्। यदर्थम् इदम् उपासनम् उक्तम् तदेव अमृतत्वम्। ब्रह्मप्राप्तिरेव अमृतत्वम् इति उक्तवान्। अतः परम् ब्रह्मैव अस्मिन् वाक्ये प्रतिपाद्यते किल अतः परम् मध्येपि दोषगन्धम् निखिल इत्यादिकं तु त्यक्तमस्ति। अत्र अस्मिन् पुस्तके निखिल दोषगन्धम् निखिल जगदेककारणभूतम् इति पङ्क्तिः स्यात्। अत्रापि नास्ति। अत्रापि नास्ति। समस्तवस्तुविशिष्टातीयं निखिल जगदेककारणभूतम् इत्येव अस्ति। निरस्त निखिल जगदेककारणभूतम् इत्यस्ति वा? अत्र तु निरस्त निखिल जगदेककारणभूतम् इत्यस्ति। निरस्त निखिल इत्यर्थमन्वयति। निरस्त निखिल दोषगन्धम् निखिल जगदेककारणभूतम् सर्वस्य विज्ञातारम् पुरुषोत्तमम् उक्त प्रकाराद उपासनादृते केन विजानीयात् इतीदमेव उपासनम् अमृतत्वोपायः इति। तत्र अतः परं ब्रह्मैव अस्मिन् वाक्ये प्रतिपाद्यते इति परमेव ब्रह्म जगत्कारणम् न पुरुषः तदधिष्ठिता च प्रकृतिः इति स्थितम्। एतावत् अरे खलु अमृतत्वम् इत्यस्य व्याख्यानं ब्रह्मप्राप्तिरेव अमृतत्वम् इति। अनन्तराधिकरणं प्रकृतिश्च प्रतिज्ञादृष्टान्त अनुपरोधात् इति। अत्र सङ्गतिं स्वयमेव भाष्यकारः वदति। एवं निरीश्वरसाङ्ख्ये निरस्ते शेषरसाङ्ख्य प्रत्यवतिष्ठते। साङ्ख्याः ईश्वरं पृथग् नाङ्गीकुर्वन्ति। तत्पक्षे पुरुषाधिष्ठिता प्रकृतिः जगत्कारणम् इति सपक्षः एतावत्पर्यन्तं निरस्तः। शेषरसाङ्ख्यानां योगमतम्। शेषरसाङ्ख्यपक्षः योगमतम्। ते तावत् ईश्वरं निमित्तकारणम् अङ्गीकुर्वन्ति। तस्य उपादानत्वं नाङ्गीकुर्वन्ति। श्रेष्ठनिरीश्वरसाङ्ख्ये निरस्ते शेषरसाङ्ख्यः प्रत्यवतिष्ठते। तत्र वदति अत्र एतावत्पर्यन्तम् अस्मिन् पादे 6 अधिकरणानि गतानि। इदं 7मम् अधिकरणम्। एतदनन्तरं सर्वव्याख्यानाधिकरणं वर्तते। 8 अधिकरणानि अस्मिन् पादे सन्ति। प्रथमतः एवं नीरीश्वरसाङ्ख्ये निरस्ते इत्यनेन अतीत अधिकरणत्रयात्मक पीठिकाद्वय निरसन प्रकारः विवक्षितः। अतीत अधिकरणत्रयात्मक पीठिकाद्वयम् इत्युक्तम्। किम् अस्ति? 6 अधिकरणानि गतानि किल, तत् पीठिकाद्वयम्। अधिकरणत्रयम् एका पीठिका। प्रथम अधिकरणत्रयं किमस्ति? आनुमानिक अधिकरणं, चमसाधिकरणम्, अनन्तरं संख्योपसंग्रहाधिकरणम्।
तत्र प्रथमतः अधिकरणत्रयेण किं कृतं पुरुषाधिष्ठित प्रकृतेः जगत्कारणत्वं तत्र निरस्तं तत्तु साक्षात् सङ्गतम् तत्र पश्यन्तु आनुमानिक अधिकरणे पुरुषाधिष्ठित प्रकृतेः जगत्कारणत्वं श्रुतिसिद्धम् इत्युक्तम् समसाधिकरणे अजामेकां लोहितशुक्लकृष्णाम् इति वाक्यम् उपादाय विचारः कृतः यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः इति वाक्यम् आश्रित्य संख्योपसङ्ग्रहाधिकरणे तत्र साक्षादेव प्रकृतिकारणत्वम् उच्यते इति आशङ्क्य खण्डनं कृतम् द्वितीय अधिकरणत्रयमस्ति किल तत्र पादसङ्गतिः नास्ति कारणत्वाधिकरणम् जगद्वाचित्वाधिकरणम् वाक्यान्वयाधिकरणम् तत्र पादसङ्गतिः नास्ति प्रसङ्गप्राप्तम् तत्र अयोगव्यवच्छेद प्रतिक्षेपः कृतः अयोगव्यवच्छेदः कृतः कारणत्वाधिकरणे तत्र जगद्वाचित्वाधिकरणे अनन्तरं वाक्यान्वयाधिकरणे च अयोगव्यवच्छेदः कृतः इदं तु स्पष्टतया तत्र आरम्भे एव अस्माभिरुक्तम् अन्ययोगव्यवच्छेदः प्रायिकः इति श्रुतप्रकाशिकायां कारणत्वाधिकरणे अतः त्रिपाद्यारम्भे तस्याः अन्ययोगव्यवच्छेदपरत्वाभिधानं प्रायिकत्वाभिप्रायं मन्तव्यम् इति कारणत्वाधिकरणे श्रुतप्रकाशिका वर्तते अनन्तरं जगद्वाचित्वाधिकरणे पूर्वाधिकरणवत् सङ्गतिः सः शब्दः पूर्ववत् इति शब्दः अत्र अस्ति वाक्यान्वयाधिकरणे वर्तते पादसङ्गत्यादिकं पूर्ववत् इति एवं पूर्वपक्षयुक्तिवशात् फलितम् अयोगव्यवच्छेद प्रतिक्षेपं दर्शयति एवमस्मिन् इति पादसङ्गत्यादिकं पूर्ववत् इति वर्तते वाक्यान्वयाधिकरणे जगद्वाचित्वाधिकरणे ताः शब्दः न दृष्टः अस्तु एवञ्च द्वितीयेन अधिकरणत्रयेण पाद असङ्गतेनापि प्रसङ्गप्राप्तेन नियमेन कारणत्वं प्रतिक्षिप्तम् तत्र छायानुसारि वाक्यविषयतया पादसङ्गतत्वेपि अयोगव्यवच्छेदप्रतिक्षेपेण उत्थितत्वात् इत्युक्तम् तेनाकारेण प्रासङ्गिकत्वमपि विद्यते एवं विकल्पेन नियमेन च कारणत्वे प्रतिक्षिप्ते समुच्चयेन कारणत्वं प्रतिक्षिप्यते इति न असङ्गति इत्यर्थः तत्र द्वितीयेन तु पाद असङ्गतेनापि पाद असङ्गतः अयोगव्यवच्छेदः तेन प्रसङ्गप्राप्तेन नियमेन कारणत्वं प्रतिक्षिप्तम् तत्र छायानुसारि वाक्यविषयतया पादसङ्गतिः यद्यपि वर्तते परन्तु अयोगव्यवच्छेदप्रतिक्षेपेण उत्थितत्वात् पाद असङ्गतिरपि वर्तते छायानुसारि वाक्यविषयत्वात् पादसङ्गतिः वर्तते
अयोगव्यवच्छेदप्रतिक्षेपः अत्र आरब्धः पूर्वपक्षिणा इति कृत्वा पाद असङ्गतिरपि वर्तते, उभयमपि वर्तते। तदनन्तरम् इदम् अधिकरणम् आरब्धं वर्तते। अत्र सङ्गतिः स्वयमेव भाष्यकारेण उक्ता। यद्यपि ईक्षणादिगुणयोगात् सर्वज्ञम् ईश्वरम् जगत्कारणत्वेन इति ग्रन्थः, वेदान्तः ईक्षणादिगुणयोगात् चेतनमेव जगत्कारणत्वेन प्रतिपादयन्ति। ईक्षतेर्नाशब्दम् इत्यादिना स्पष्टीकृतमिदम्। परन्तु वेदान्तेनैव जगदुपादानतया प्रधानमेव प्रतिपाद्यते इति ज्ञायते। कथम्? तत्र वेदान्ताः ईक्षणादिगुणयोगात् चेतनमेव जगत्कारणम् अभिदधति यद्यपि, तथापि वेदान्ताः एव जगदुपादानतया प्रधानमेव प्रतिपादयन्ति। सत्यम्, ईश्वरम् जगत्कर्तारम् स्वीकुर्मः, उपादानत्वम् परम् प्रधानस्यैव वेदान्ते उक्तमिति कृत्वा उपादानत्वम् ईश्वरस्य मास्तु। न हि वेदान्ताः सर्वज्ञस्य अपरिणामिनः इति ग्रन्थः। अयम् सर्वज्ञः, परिणामरहितः, अधिष्ठाता ईश्वरः। अधिष्ठेयेन अचेतनेन परिणामिना प्रधानेन विना जगतः कारणत्वम् वक्तुं शक्नुवन्ति न वक्तुं शक्नुवन्ति। वेदान्ताः सर्वज्ञस्य अपरिणामिनः अधिष्ठातुः ईश्वरस्य अधिष्ठेयेन अचेतनेन परिणामिना प्रधानेन विना जगत्कारणत्वं वक्तुं शक्नुवन्ति। अस्य ग्रन्थस्य तात्पर्यमेवं वर्तते, सत्यं वेदान्ताः ईश्वरस्य जगत्कारणत्वं वदन्ति, तथापि ईश्वरः अधिष्ठाता, ईश्वरः सर्वज्ञः, ईश्वरः अपरिणामी। सः तम् ईश्वरम् जगत्कारणत्वेन वदन्तः वेदान्ताः अधिष्ठेयेन परिणामिना अचेतनेन प्रधानेन विना जगत्कारणत्वं वक्तुं शक्नुवन्ति वा? तर्हि प्राप्ताप्राप्तविवेकन्यायेन प्रधानस्यैव उपादानत्वं लब्धम्। तत्र प्रमाणं प्रदर्शयति निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनं। निरवयवं क्रियारहितं षडूर्मिरहितं निरवध्यं निरञ्जनं कर्मसम्बन्धरहितं कर्मफलरहितं। स वा एष महान् अजः आत्मा अजरः अमरः। विकारजननीम् अज्ञाम् अष्टरूपाम् अजां ध्रुवाम्। अष्टरूपाम् इत्यत्र अष्टरूपात्मकप्रकृतिरस्ति किल, अष्टौ प्रकृतयः षोडश विकाराः इति उच्यते किल। तथा अर्थवर्णनं भूमिरापोनलो वायुः इत्युक्त अष्टरूपं पूर्वं व्याख्यानं कृतम् अस्ति किल। अष्टरूपाम् इति तत्र पूर्वम् उक्तमस्ति। अष्टरूपाम् इत्यस्य तथा व्याख्यानं कृतमस्ति समसाधिकरणे। भूमिरापोनलो वायुः इति। तथापि अत्र दोषः एव अर्थः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इति यम्ये भिन्ना प्रकृतिरष्टधा इति। अष्टौ प्रकृतयः इत्यत्र तदेव उच्यते। महाभूतानि पञ्च, षोडशविकारेषु महाभूतानि नागच्छन्ति किल। तत्र तु एकादश इन्द्रियाणि, षोडश मध्ये एकादश इन्द्रियाणि
शब्दादयः पञ्च आगच्छन्ति। अर्थः एव ध्यायते अध्यासिता तेन तन्यते प्रेरिते पुनः सूयते पुरुषार्थञ्च तेनैव अधिष्ठिता जगत् गौरनाद्यन्तवती सा जनित्री भूतभाविनी इति प्रकृतिः उपादानभूता ताम् अधिष्ठायैव ईश्वरः विश्वं जगत् सृजति इति श्रूयते। सूयते पुरुषार्थञ्च तेनैव अधिष्ठिता जगत् इति। अस्मान् मायी सृजते विश्वमेतत् तस्मिंश्चान्यो मायया सन्निरुद्धः इति। मायां तु प्रकृतिं विद्यात् मायनं तु महेश्वरम्। माया शब्देन प्रकृतिः उच्यते। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। मया अध्यक्षेण अधिष्ठात्रा मया प्रकृतिः सचराचरम् सूयते। एवम् अश्रुते प्रधान उपादानत्वे इति ग्रन्थः तत्र उच्यते। अस्तु प्रधानस्य उपादानत्वम् अत्र कुत्र उक्तमस्ति? प्रकृतिः सर्वं जनयति उक्तम्, परमात्मा प्रकृतिम् अधिष्ठाय जनयति इति उक्तम्। तत्र प्रधानस्य जगत्कारणत्वम् उक्तम्, प्रधानस्य उपादानत्वं कुत्र उक्तम् इति चेत् तत्र प्रकृतिः सूयते सचराचरम् इति स्पष्टतया प्रकृतेः उपादानत्वम् उक्तम्। विकारजननीम् अज्ञाम् इति विकारित्वमपि उक्तमस्ति। एवञ्च प्रकृतेः उपादानत्वं श्रुतिसिद्धम्। प्रकृतेः उपादानत्वं श्रुतौ असिद्धं चेदपि ब्रह्मणः जगत्कारणत्व अन्यथानुपत्त्यैव प्रधानस्य उपादानत्वं वक्तव्यम्। यतः अपरिणामिनः सर्वज्ञस्य चेतनस्य स्वयम् उपादानत्वं तु न भवति किल। चेतनस्य परिणामरहितस्य कथम् उपादानत्वं वक्तुं शक्यते? ज्ञातं वा? परिणामराहित्यमेव प्रयोजितं किल। परिणामराहित्यं चेतनत्वं एतत् सर्वं कथं चेतनः चेतनाचेतनप्रपञ्चरूपेण कथं विद्यमानस्य उपादानं भवितुमर्हति? उपादानं तावत् स्वसदृशं प्रति किल भवितुमर्हति। प्रपञ्चस्तावत् चेतनाचेतनमिश्रः। चेतनाचेतनमिश्रं प्रपञ्चं प्रति चेतनस्य कथम् उपादानत्वं भवितुमर्हति? प्रकृतेस्तावत् अचेतनाय अचेतनं प्रति उपादानत्वं भवितुमर्हति। ब्रह्मणः जगत्कारणत्वश्रुति अन्यथानुपत्त्यैव प्रधानस्य उपादानत्वं वक्तव्यम्। तत् श्रुतमेव, श्रुतिर्नास्ति चेदपि। अनन्तरं लोकन्यायोऽपि उच्यते। लोके निमित्तोपादानयोर्भ्यः अत्यन्तभेदः दृश्यते। अत्यन्तभेदशब्देन शरीरशरीरीभावः निरस्यते पूर्वपक्षिणा। वयमपि प्रधानस्य जगत्कारणत्वं स्वीकुर्मः, परन्तु प्रधानं ब्रह्मणः अत्यन्तभिन्नं नास्ति। अत्यन्तभिन्नम् इति शब्दस्य भेदे अत्यन्तत्वं नाम पृथक् स्थित्यर्हत्वं, पृथक् स्थितिप्रतिपत्त्यादि अर्हत्वम्। दण्डादयः सुनिष्ठाश्च इति भाष्ये भाषितं किल। दण्डादीनाम् इव प्रधानस्य ब्रह्मण अत्यन्तभेदः नास्ति। अत्यन्तभेदः लोके दृश्यते। कुलालघटे कुलालमृदोः मृत्सुवर्णादेः अचेतनस्य घटकटकादि उपादानत्वं चेतनस्य कुलालसुवर्णकारादेर्निमित्तत्वं च नियतम् उपलभ्यते। अयं तु अचेतनः, अयम् अन्यः तावत् चेतनः। नियतम् उपलभ्यते इति अचेतनस्यैव उपादानत्वं चेतनस्य निमित्तत्वम् इति निमित्तोपादानयोः अत्यन्तं भेदः।
निमित्तत्व उपादानत्वयोः नियतं सामानाधिकरण्य उपलभ्यते, नियतम् असामानाधिकरण्य उपलभ्यते इति। किञ्च कार्यस्य निष्पत्तिस्तावत् अनेक कारकाणि अपेक्षते। घटस्य उत्पत्तिं प्रति बहूनि कारकाणि अपेक्षन्ते। एवञ्च निमित्तोपादानयोः तत्र भेदनियमः अपेक्षितः। निमित्तोपादानयोः भेदनियमं कार्यनिष्पत्तेः अनेककारकसव्यपेक्षत्वनियमञ्च अतिक्रम्य एकमेव ब्रह्म उपादानं निमित्तञ्च इति प्रतिपादयितुं न प्रभवन्ति वेदान्तवाक्यानि। वेदान्तवाक्यान्यपि वह्निना सिञ्चति इवत् तत्र बाधितार्थकम् अयोग्यार्थं प्रतिपादयितुं न शक्नुवन्ति इति। ब्रह्म अभिन्ननिमित्तोपादानम् इति वदतां कः अभिप्रायः? ब्रह्मापेक्षया अन्यत् किमपि नापेक्षितम्। अतः ब्रह्म निमित्तकारणमेव न उपादानम्। उपादानं तु तदधिष्ठितं प्रधानमेव, ब्रह्मणा अधिष्ठितं प्रधानमेव इति योगशास्त्रज्ञाः पृच्छन्ति। योगिनः पातञ्जलयोगभाष्यमस्ति। योगशास्त्रम् एकाध्यायात्मकमेव योगशास्त्रं वर्तते, तत्र पृच्छन्ति। एवं प्राप्ते अभिधीयते प्रकृतिश्च प्रतिज्ञादृष्टान्त अनुपरोधात् इति। प्रकृतिश्च ब्रह्मणः निमित्तत्वं तु ज्ञातमेव, ब्रह्म प्रकृतिश्च प्रकृतिरपि भवति। कथम्? उपादानञ्च भवति। न निमित्तकारणमात्रं ब्रह्म, उपादानकारणञ्च ब्रह्मैवेत्यर्थः। कुतः? प्रतिज्ञादृष्टान्त अनुपरोधात्, प्रतिज्ञादृष्टान्तयोः अनुपरोधात्। एवमेव हि प्रतिज्ञादृष्टान्तो नोपरुध्येते, एवमेव हि प्रतिज्ञादृष्टान्तो नोपरुध्येते इति। एवम् उच्यते चेदेव प्रतिज्ञादृष्टान्तयोः उपरोधः न भवति। प्रतिज्ञादृष्टान्त अनुपरोधादिति ग्रन्थस्य यदि ब्रह्मणः प्रकृतित्वं नोच्यते तर्हि प्रतिज्ञादृष्टान्त उपरोधः स्यात् तर्कः अर्थः। यदि ब्रह्मणः जगदुपादानत्वं नोच्यते तर्हि प्रतिज्ञादृष्टान्तयोः उपरोधः स्यात्। प्रतिज्ञा कथमस्ति? स्तब्धोऽसि उत तमादेशमप्राक्ष्य येनाश्रितं श्रुतं भवति अपतं मतम् अविज्ञातं विज्ञातम् इति एकविज्ञानेन सर्वविज्ञानविषयिणी प्रतिज्ञा। दृष्टान्तः एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा कदा भवति? ब्रह्मविज्ञानेन सर्वविज्ञानं भवति इति प्रतिज्ञा। ब्रह्मणः उपादानत्वाभावे कथं भवति? न हि कुलालस्य विज्ञानेन घटादयः ज्ञाताः भवन्ति, मृदः विज्ञानेन तु तत्कार्यभूताः सर्वे पदार्थाः मृत्वेन ज्ञाताः भवन्ति। दृष्टान्तः यथा सौम्येकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात्, यथा सौम्येकेन लोहमणिना सर्वं काष्णायसं सर्वं लोहमयं विज्ञातं स्यात्, यथा सौम्येकेन लोहमणि नखनिकृन्तनेन सर्वं काष्णायसं विज्ञातं स्यात्। वाचारम्भणं विकारो नामधेयं वृत्तिकेत्येव सत्यम्। तत्र तु पश्यतु, एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातम्। मृत्पिण्डः नाम पिण्डत्वावस्थापन्ना मृत्, तेन पिण्डेन ज्ञातेन तत् मृत्पिण्डेन तत्र उत्पाद्यमानाः घटशरावादयः सर्वेपि मृत्वेन ज्ञाताः भवन्ति। मृत्वेन ज्ञाताः भवन्ति, शरावत्वेन ज्ञाताः, घटत्वेन ज्ञाताः मा भुवन्, तथापि मृत्वेन तु ज्ञाताः भवन्ति किल, एते मृत्पदार्थाः इति तदेव उच्यते। ब्रह्म जगतः निमित्तकारणमेव यदि स्यात् तर्हि तद्विज्ञानात् समस्तं विज्ञातं न स्यात्। तदा तद्विज्ञानात् न समस्तं जगत् विज्ञातं न स्यात्।
न समस्तं जगत् विज्ञातुं स्यात् न हि कुलालादिविज्ञानेन घटादिः विज्ञायते। अतः प्रतिज्ञादृष्टान्तयोः बाधे एव। यदि ब्रह्म उपादानमित्युच्यते तदानीम् उपादानभूत अमृतपिण्ड लोहमणि नखनिकृन्तन विज्ञानेन घटमणिक कटक मुकुट वासी परश्वथादि तत्कार्य विज्ञानवत् घट मणिक इति कश्चित् मृद्विकारः पदार्थः, कटक मुकुट इति तावत् लोहमय पदार्थः। यथा सौम्येकेन लोहमणिना सर्वं लोहमयं विज्ञातुं स्यात् इत्यत्र कटकमुकुटपदे तदर्थम् उपात्ते वासी परश्वथ आदि इत्यस्ति किल। वासी परश्वथः एतदुभयमपि कस्य विकारः? काष्णायसं। सर्वं काष्णायसम् इत्युक्तं किल। तत्र नखनिकृन्तन इत्यस्ति किल। नखनिकृन्तन इति तु कश्चित् विकारविशेषः। तेन विज्ञातेन सर्वं काष्णायसं कथं विज्ञातुं स्यात् इति कश्चित् प्रश्नः भवति। अतः नखनिकृन्तन इति शब्दः कश्चित् अयःपिण्डे प्रयुक्तः इति मन्तव्यम्। कस्मिंश्चित् अयःपिण्डे नखनिकृन्तनशब्दः प्रयुक्तः इति मन्तव्यम्। तदेव विज्ञानवत् निखिलजगदुपादानभूते ब्रह्मणि विज्ञाते तत्कार्यं निखिलं जगद् विज्ञातं भवति। तत्र पृच्छ्यते ब्रह्मणि विज्ञाते सर्वं कथं विज्ञातं भवति चेत् कारणमेव अवस्थान्तरापन्नं कार्यमित्युच्यते, न तु द्रव्यान्तरम्। मृदपेक्षया घटः अन्यद्रव्यं नास्ति। अतः कार्यकारणरूपेण अवस्थितमृत्तद्विकारादिदर्शनेन प्रतिज्ञासमर्थनात् कार्यकारणरूपेण अवस्थित मृत् तद्विकारादिनिदर्शनेन दृष्टान्तेन मृत् तद्विकारादिदृष्टान्तेन प्रतिज्ञासमर्थनं दृष्टान्तेन प्रतिज्ञासमर्थनं कृतमस्ति। ब्रह्म जगदुपादानं चेत् निश्चीयते। ब्रह्म जगदुपादानमपि भवति चकारे विशेषः। तत्र निमित्तोपादानयोर्भेदः श्रुत्यैव प्रतीयते इति पूर्वपक्षिणा उक्तम्। श्रुत्या कुत्र प्रतीयते इति चेत् नास्ति। निष्कलं निष्क्रियं शान्तम् निष्कलं निष्क्रियं शान्तम् इत्यनेन तस्य तावत् परिणामित्वाभावः लब्धः। तेनैव अधिष्ठिता जगत् सूयते पुरुषार्थम् इत्यादिना अस्मान्मायी सृजति इत्यादिना च श्रुत्यैव प्रतीयते भेदः निमित्तोपादानयोर्भेदः इति। अथवा श्रुत्यैव प्रतीयते श्रुत्यन्यथानुपत्त्यैव प्रतीयते इत्यपि वक्तुं शक्यते। ब्रह्मणः जगत्कारणत्वम् इति उक्तं श्रुत्या तत् प्रधानस्य उपादानत्वं विना न सम्भवति। सर्वज्ञस्य अपरिणामिनः ब्रह्मणः उपादानत्व अभावात् इति तत्र उच्यते निमित्तोपादानयोः ऐक्यप्रतीतेः इति। उततमादेशम् अप्राक्ष्यः इति ऐक्यं किल उच्यते श्रुत्या। स्वारस्यमस्ति। अस्मिन् अधिकरणे योनिष्ठिः गीयते साक्षाच्च उभयां नानादिति सूत्राणि इत्यादि सूत्राणि सन्ति। साक्षाच्च उभयां नानात् इदमेव निमित्तम् इदमेव उपादानमिति श्रुतिरे ब्रह्मवनं ब्रह्मस वृक्षासीदिति वदति इति सूत्रकारः ब्रवीति। अत्र किञ्चित् स्वारस्यमस्ति। उततमादेशमप्राक्ष्यः येनाश्रुतं भवति इत्युक्तं किल। तम् आदेशम् तम् आदेशशब्देन प्रशासिता अभिधीयते। अत्र तु आदिश्यते प्रशिष्यते अनेन इति आदेशः। आदिश्यते प्रशिष्यते अनेन इति आदेशः। भाष्यकारस्य निर्वाहः अयमेव प्रशासनम् आदेशशब्दार्थः इति भाष्यं कुत्र वेदार्थसङ्ग्रहे प्रशासनम् करणव्युत्पत्तिः भाष्यकारेण आश्रिता। अत्रापि प्रशिष्यते अनेन इति आदेशः।
अकर्तरि च कारके संज्ञायाम् इति सूत्रम्। कर्तरि घञ् न भवति। कर्णे घञ् भाष्यकारेण विवक्षिता। कर्णे घञ् भाष्यकारेण विवक्षितः, परन्तु तत्र महान् विचारः कृतः भवतु। कर्णे घञ् भाष्यकारस्य सम्मतः एतस्य वा अक्षरस्य प्रशासने गार्गी इत्यादि श्रुते। ज्ञातं वा? इत्यादि श्रुते। तत्र करणत्वं ब्रह्मणा कथं भवति? करणत्वेन कर्ता विवक्षितः इति। अतः स्वारस्यमस्ति। आदेशं तम् आदेशम् अप्राक्ष्यः तर्हि किं भवति? प्रशासनकरणं कर्ता प्रशासनकरणत्वेन विवक्षितः, तर्हि आदेष्टा अर्थः। तर्हि निमित्तत्वं लब्धम्, प्रशासितृत्वं लब्धम्। प्रशासितुः तम् इति निर्देशः वर्तते। तम् इति किम्? येनाश्रुतं श्रुतं भवति, अमतं मतं, अविज्ञातं विज्ञानं तम् आदेशम्। यस्य विज्ञानेन सर्वं विज्ञातं भवति तम्। यस्य विज्ञानेन सर्वं विज्ञातं भवति तेन उपादानत्वमुक्तम्। उपादानभूतं तम् निमित्तभूतम् अप्राक्ष्यः इति। येनाश्रुतं श्रुतं भवति, येन अधिष्ठात्रा श्रुतेन, येन आदेशेन अधिष्ठातृभूतेन श्रुतेन अश्रुतमपि श्रुतं भवति इति निमित्तोपादानयोः ऐक्यं प्रतीयते। सदैव सौम्येनमग्रासीदेकमेव इति प्राक्सृष्टेः एकत्वावधारणात्, अपि च सदैव सौम्येनमग्रासीदेकमेव द्वितीयमिति सृष्टेः प्राग् एकत्वम् उक्तम्। अद्वितीयपदेन अधिष्ठात्रनिषेधोऽपि लब्धः। अत्र सदैव इति श्रुतेः अद्वैति अभिमतः वाक्यार्थः श्रुतप्रकाशिकायां वर्णितः, भाष्ये वर्णितः। परन्तु श्रुतप्रकाशिकायां तत्र अन्यथा विवरणं कृतं। श्लोकः अन्यादृशः वर्तते। वृक्षस्य शाखाया दृष्टान्तः वक्तव्य, अन्यथा विवरणं वर्तते इति भावप्रकाशिकायां दृष्ट्वा तत्र निर्णयः कृतः वर्तते। तत्र इदं परमतं, तत्र एवं कथनेन परमतस्य कापि अनुवृत्तिर्नास्ति इति वर्णनं कृतमस्ति। तत्र तं श्लोकम् अनुसृत्य श्रुतप्रकाशिकायां परमत अनुवादः नास्ति। भावप्रकाशिकायां तद् द्रष्टव्यम्। अस्तु। एवञ्च अस्माकं रीत्या अद्वितीयम् इत्यनेन लोके सामान्यतः उपादानपदार्थः अधिष्ठातृसापेक्षः वर्तते, तथा अत्र नास्ति इति उच्यते। एवं सति प्रश्नः, विकारजननीं गौरणाद्यवन्ती इत्यादिभिः प्रकृतेः आद्यन्तविरहेण नित्यत्वम्, अनाद्यन्तवती इत्यनेन नित्यत्वम्, जगदुपादानत्वञ्च श्रूयते किल, तत्कथम् उपपद्यते इति चेत् तदेव अत्र सिद्धान्तप्रवचनं करोति भाष्यकारः। अविभक्तनामरूपं कारणावस्थं ब्रह्मैव प्रकृतिशब्देन अभिधीयते। तत्र प्रकृतिशब्देन किम् उच्यते? अविभक्तनामरूपं ब्रह्मैव उच्यते। विकारजननीम् अज्ञाम् अष्टरूपाम् अजां ध्रुवाम् इत्यस्ति किल, तत्र गौरणाद्यन्तवती सा जनित्री भूतभाविनी इत्यत्र प्रकृतिशब्देन परमात्मा उच्यते। अविभक्तनामरूपं कारणावस्थं ब्रह्म। अविभक्तनामरूपत्वं नाम विशेषणे नामरूपविभागः नास्ति। ब्रह्मणे सर्वदा एकरूपत्वमेव। विशेषणद्वारा ब्रह्मणि नामरूपविभागः कदाचित् अस्ति कदाचित् नास्ति। यदा नास्ति तदानीं प्रकृतिः इत्युच्यते। ब्रह्मव्यतिरिक्तवस्त्वन्तराभावात्, ब्रह्मव्यतिरिक्तं वस्तु नास्ति इति पंक्तिः। ब्रह्मव्यतिरिक्तवस्त्वन्तराभावात् नाम ब्रह्मव्यतिरिक्त
अब्रह्मात्मक ब्रह्म व्यतिरिक्त ब्रह्म पृथग्भूत वस्तुन्तरं तु नास्त्येव। अतः प्रकृतिशब्देन ब्रह्मैव उच्यते। तत्र प्रमाणं सर्वं तं परादात् योऽन्यत्र आत्मनः सर्वं वेद, आत्मनः अन्यत्र पृथक्तया सर्वं यः वेद तं सः पदार्थः निन्दति। यत्र त्वस्य सर्वम् आत्मैव अभूत्, यदा तु अस्य सर्वम् आत्मैव अभूत् प्रकाशते, परमात्मात्मकमेव प्रकाशते, तत्केन कं पश्येत्। सर्वं खल्विदं ब्रह्म ऐतदात्म्यमिदं सर्वम् इति कार्यावस्थं कारणावस्थं च सर्वं जगत् ब्रह्मात्मकमिति श्रवणाच्च सर्वं खल्विदं ब्रह्म इदं ब्रह्म सर्वं सर्वमिदं खलु सर्वमिदं ब्रह्मैव खलु सर्वमिदं ब्रह्मैव खलु तज्जलान् सर्वमिदं कार्यावस्थं ब्रह्म तत्र उच्यते। ऐतदात्म्यमिदं सर्वम् इत्यत्र कार्यावस्थं ब्रह्म उच्यते इदम् इत्यनेन। एतदुक्तं भवति यः पृथ्वीमन्तरे सञ्चरन् इत्यारभ्य यो व्यक्तमन्तरे सञ्चरन् इति श्रुतिः वर्तते सुबालोपनिषदि। अत्र किं भवति, पृथिवीम् आरभ्य अव्यक्तम् अचिद्व्यष्टिः, अनन्तरम् अक्षरं चित् समष्टिः, तमः तावत् अचित् समष्टिः। यः पृथिव्यां तिष्ठन् इत्यारभ्य यात्मनि तिष्ठन् इति पर्यन्तं सर्वे पदार्थाः उक्ताः। एवञ्च सर्वचेचिद्वस्तुशरीरकत्वं सर्वदा परमात्मनः वर्तते। सर्वचेचिद्वस्तुशरीरतया सर्वदा सर्वात्मभूतं परं ब्रह्म कदाचित् विभक्तनामरूपं कदाचिच्च अविभक्तनामरूपं भवति। कदाचिच्च अविभक्तनामरूपं भवति। यदा विभक्तनामरूपं तदा बहुत्वेन कार्यत्वेन उच्यते। नामरूपविभागः यदा भवति तदानीं बहुत्वं कार्यत्वं च ब्रह्मणि भवति। यदा अत्र बहुत्वं तावत् कारण वस्तुद्वारा, यदा तत्र विभक्तनामरूपत्वं नास्ति तदा भगवत्पदार्थाः न सन्ति वा इति चेत् तदानीपि ते पदार्थाः आसन्नेव, परन्तु तेषां पृथक् प्रतिपत्तिः पृथक् व्यवहारः नास्ति इति कृत्वा सूक्ष्मचेतनाचेतनविशिष्टत्वमेव एकत्वशब्दार्थः। बहुत्वप्रतिसम्बन्धि एकत्वम् एतादृशमेव भवितुमर्हति। बहुस्यां प्रजायेय सदैव सौम्यनमग्राधि एकमेवाद्वितीयमिति एकस्य सतः बहुभवनम् उक्तम्। एवं सर्वदा चेचिद्वस्तु शरीरस्य ब्रह्मणः अविभक्तनामरूपाया कारणावस्था सा गौरणाद्यन्तवती विकारजननीमज्ञाम् अजामेकाम् इत्यादिभिः अभिधीयते। एवञ्च एतादृशशब्दैः प्रकृतिर्नाभिधीयते, तच्छरीरकं ब्रह्मैव अभिधीयते इति स्थितिः। अत्र कश्चित् प्रश्नः, तत्र सदैव सौम्यनमग्राधि एकमेवाद्वितीयमित्यत्र एकशब्दः वर्तते। बहुस्यां प्रजायेय इत्यत्र बहुशब्दः वर्तते। अत्र एकत्वं किं रूपम्? सजातीयद्वितीयरहितत्वरूपम्। सूक्ष्मचेतनाचेतनविशिष्टम् अत्र उच्यते इति सर्वथा उच्यते। सकलचेतनाचेतनविशिष्टत्वरूपेण द्वितीयं वस्तु तत्र नास्ति इति उच्यते। स्वसजातीयद्वितीयरहितत्वं तत्र उच्यते। एवञ्च सदैव सौम्यनमग्राधि एकमेवाद्वितीयम् इत्यत्र उच्यमानं ब्रह्म विशिष्टं ब्रह्म तस्य बहुस्यां प्रजायेय इति कथनं वर्तते। बहुस्यां प्रजायेय इति कथनं वर्तते, बहुत्वम् उक्तमस्ति। तर्हि बहुत्वं कथमागच्छति? विशिष्टं ब्रह्म इत्युक्तं तत् पृथग्भूतं वस्तु लोके नास्त्येव इत्यपि उक्तं, तर्हि बहुत्वं कथमागच्छति? प्रश्नः ज्ञायते वा न वा? इत्युक्ते विशेषणेषु बहुत्वम् आगच्छति इति वक्तव्यम्। विशेषणेषु बहुत्वम् आगच्छति इति वक्तव्यम्। तत्र विशेषणं किम् अस्ति? प्रकृतिः, जीवाः। जीवास्तु बहवः, प्रकृतिस्तावत्
प्रकृतिः एका, प्रकृतिः एका, तस्याः भूतानि जायन्ते, पंचभूतानि जायन्ते इति वक्तव्यम्। महान् अहंकारः पंचभूतानि जायन्ते इति वक्तव्यम्। पंचभूतानि जायन्ते इति वक्तव्यम्। तर्हि प्रश्नः, पंचभूतानि जायन्ते इति वक्तव्यं किल, तर्हि विशेषणद्वारा बहुत्वं वक्तव्यम्, विशेषणद्वारा बहुत्वं वक्तव्यम् इति। तत्र प्रश्नः, विशेषणद्वारा बहुत्वम् उच्यते, पूर्वमेव बहुत्वं विशेषणेषु अस्ति किल, पूर्वमपि जीवानां बहुत्वमस्ति, विशेषणेषु जीवेषु बहुत्वमस्ति। पूर्वोक्त एकत्वम् इदानीं नास्ति इति वक्तव्यम्। पूर्वोक्त एकत्वम् इदानीं नास्ति इति वक्तव्यम्। तत् नास्ति तदेव, तद् एकत्वं नास्ति इति कथं चेत्, प्रकृतौ यत् बहुत्वमस्ति तद्बहुत्वविवक्षया बहुत्यां प्रजायेय इत्युक्तम्। एतादृशक्लिष्टकल्पना किमर्थं क्रियते, पूर्वं ब्रह्मैव आसीत् अनन्तरं बहु अभवत् इति वक्तुं शक्यते किल, यादवप्रकाशरीत्या। तथा रीतिः केनापि नोच्यते, अद्वैतिनापि नोच्यते। इयं गतिः क्लिष्टगतिः सर्वेणापि आदर्तव्या। कुतः, अस्माभिस्तावत् पारमार्थिकः बहुत्वादिः उच्यते, यतः श्रुत्यन्तर अनुसारः। श्रुत्यन्तरेषु बहुत्र जीवानां बहुत्वं नित्यत्वं च उक्तम्। श्रुत्यन्तरे एव प्रकृतेः ब्रह्मापेक्षया भेदः अपि उक्तः। प्रकृते तावत् सदैव सौम्यमग्रासीत् एकमेव अद्वितीयम् इति प्राक्सृष्टे एकत्वम् उक्तमस्ति। सर्वानुरोधेन अस्माभिः एवं निर्णयः क्रियते। यादवप्रकाशपक्षः वक्तुं तु न शक्यते, अद्वैतपक्षः स्वीकर्तुं शक्यते किल, तत्रापि गौणीवृत्तिः स्वीकर्तव्या, परन्तु तत्र इतोपि महान् क्षोभः तस्मिन् पक्षे, अविद्यादिकं कल्पनीयम् इति।